फलभेदकर्मकृतिनी या भारवेर्भारती या माघस्य मनीषिगम्यवचसाम् सर्वं प्रशाख्यायिनी श्रीहर्षस्य च विद्वदौषधवचः सारार्थसंज्ञापिनी यश्चाप्याकलयन् कवीश्वरगिरां सर्वं रहस्यं सुधी यः काव्यार्थसमस्तशास्त्रकुशलो वाग्मी कवीनां कविः नीतिज्ञः पदवाक्यशास्त्रनिपुणो यो वेदवेदान्तवेद् श्रीकोराचलमल्लिनाथमतिमन्मल्लाय तस्मै नमः। I hope मान्याः अस्माकं सौभाग्यमिदं यत् संस्कृत अकाडेमी मल्लिनाथमनीषा इति विषयम् अङ्गीकृत्य त्रिदिवसीय राष्ट्रीयसङ्गोष्ठीम् आयोजयति। एतादृश अनुसन्धानविषयाः बहु विरलतया अङ्गीक्रियन्ते। यतोहि पत्रसमर्पकाः समर्थाः पत्रसमर्पकाः विरलाः भवन्ति। तथापि साहसं प्रदर्श्य अस्माकं निदेशकाः बहु परिश्रमेण पत्रवाचकान् अपि प्रेरयित्वा दूरात् समीपात् अपि प्रचोद्य एवं आयोजयन्ति। अत्र अस्माकं निदेशकानामेव अधिकं दायित्वम् अस्ति। अत्र भवन्तः एव प्रमाणं। वयं निमित्तमात्रं ये आगच्छन्ति तान् उपविश्य वयं चालयामः। किन्तु अत्र एकत्र ये आहूताः ते तु तेषां महोदयानाम् आह्वानेनैव। अस्तु, ह्यः उद्घाटनसत्रं महता वैभवेन सम्पन्नं विद्वत्तलजाः अस्मान् प्रबोधितवन्तः मल्लिनाथमनीषायाः विषये। अनन्तरं द्वितीय अपराह्ने प्रथमं सत्रं सम्पन्नं, तत्रापि विद्वत्प्रपूर्णानि पत्राणि समर्पितानि। द्वितीयदिने अस्मिन् वयं पुनरेकवारं द्वितीयं सत्रम् आयोजयामः। अत्र पत्रसमर्पकाः सन्ति। प्रथमं तावत् सत्रस्य अध्यक्षः सूर्यप्रसादवर्यः। एषः उस्मानिया विश्वविद्यालये कृतविद्यः। तमहं सस्नेहम् आह्वयामि वेदि समलिप्रियतामिति। सूर्यप्रसादवर्यस्य संक्षिप्तं परिचयं प्रस्तौमि। उस्मानिया विश्वविद्यालयस्यैव शिष्यपरम्परायाम् अन्तर्भवति इति अस्माकं विश्वविद्यालयस्य गौरवमस्ति। तदनन्तरं तिरुपतौ शिक्षाशास्त्री शिक्षाचार्य उपाधिम् अपि अलभत। तदनन्तरं वाक्यपदीयम् आश्रित्य PhD अतिक्लिष्टं ग्रन्थं वाक्यपदीयम् आश्रित्य विद्यावारिधि उपाधिं प्राप्नोत्। उस्मानिया विश्वविद्यालयात् एव प्राप्नोत् इति अभिमानः विषयः। तदनन्तरं ततः कदाचित् शिक्षकरूपेण कार्यं श्रीहरिकोटा तत्र केन्द्रीयविद्यालये खलु केन्द्रीयविद्यालयः परन्तु अन्तरिक्षकेन्द्रीयविद्यालयः तेषामेव किञ्चित् कालम् उपाध्यायवृत्तिम् अङ्गीकरोत्। तदनन्तरं पूरीपरिसरे खलु पूरीपरिसरे इदानीं केन्द्रीयसंस्कृतविश्वविद्यालयः पूरीपरिसरे अध्यापकवृत्तिं प्राप्नोत्, असिस्टेण्ट् प्रोफेसर् पदं प्राप्नोत्। प्रकृतं तु देहल्याः परिसरे कार्यं करोति। अस्माकम् आह्वानम् अङ्गीकृत्य आगतवते सूर्यप्रसादमहोदयाय स्वागतं करोमि। अस्मिन् सत्रे पत्रं प्रस्तोतकामाः सन्ति। येषां नामानि अहं लिखामि। ते कृपया मञ्चस्थम् आसनम् अलङ्कुर्वन्तु।
అస్తివ బాస్మతి రాము ఈ మూల ఉన్నాయి పట్టి అచ్చా ప్రెజెంటేషన్ अरुणागंटी वर्य अस्तु यथा अस्माकं वयं तु सम्प्रदायः वेङ्कटेश्वर महोदयः अहल्या महोदय अस्मिन् अवसरे सत्राध्यक्षः सूर्यप्रसादः महोदयः अपि पत्रवाचनं करोति अहं चिन्तयामि सन्तोष महोदयः अपि तदेव करोति अहम् अपि मम पत्रवाचनं यत्र करोमि रमावर्य अत्रैव पत्रवाचनं करोति 7 जनाः अस्मिन् सत्रे अधुना अरुणागट्टिवर्याम् अहम् आह्वयामि कुरुक्षेत्रे अर्जुनः पुत्रः महान् योधः కొంచెం ముందుకు లేకుండా सर्वकषा व्याप्तो उत्तरदिशा मलिनाथस्य राजनीतिवैदुष्यम् यदा कुरुक्षेत्रे अर्जुनपुत्रः अनेके योधाः महायोधाः उपस्थिताः आसन् मया पुत्रः अपि पण्डिताः गुरवः उपस्थिताः अहमपि तदेव मनस्थितिः अनुभवामि इदानीं गुरूणाम् आशीर्वादेन शिशुपालवधस्य द्वितीयसर्गे माघेन उद्धवद्वारा कथितस्य राजनीतिशास्त्रस्य काञ्चन नियमान् प्रस्तुतीकर्तुम् अल्पप्रयत्नं करोमि। संस्कृतभाषा विधिनाशासे महाकवि माघः महातेजशाली नक्षत्रं भवति। तस्य महाकवेः एकमेव अनघस्य सदृशं काव्यं शिशुपालवधम् इति नाम्ना पञ्चमहाकाव्येषु प्रसिद्ध्यति। माघकाव्यपठनेन मेघसन्देशकाव्यपठनेन च पंडितानां समस्तमपि जीवितं व्यतीतम्। अतः एव माघे मेघे गतव्ययः इति वयः इति प्रशस्ति प्रसिद्धाः। अस्मिन् काव्ये बहवः अमूल्याः शास्त्रीयविषयाः निक्षिप्ताः सन्ति। तेषां ज्ञानेन मननेन चिन्तनेन च कालः महान् गच्छति इति एतद् वाक्यस्य अभिप्रायः। माघकाव्ये शब्दवैदुष्यं वर्तते। केवलं नवसर्गाणां पठनेन सम्पूर्णशब्दकोशस्य अभिज्ञानं जायते। अतः एव नवशब्दगते माघे नवशब्दो न विद्यते। एवं महायशसम्पन्नस्य माघकाव्यस्य प्रसङ्गे काव्येषु माघः इति कीर्तिः सुप्रस्ताः। मल्लिनाथसूरिः अपि माघ महाकवि इव महापण्डितः सर्वशास्त्रपारङ्गतः। द्वयोः आलोचनासरणिः चिन्तनधारा अपि समानमेव। अतः एव मल्लिनाथेन माघस्य चिन्तनं सम्यक् रूपेण सर्वकषाटीकायां प्रस्फुटति। सर्वकषाटीका अतीव भावगम्भीर वैदुष्यपूर्णं व्याख्यानम् अस्ति। व्याख्यानस्य प्रारम्भे काव्यस्य प्रशंसां कुर्वन् मल्लिनाथः एवं वदति, ये यथार्थपरीक्षणप्रणयिनो ये वा गुणानुक्रिया शिक्षाकौतिकिनो विहर्तुमनसो ये च जनेरध्वनि क्षुभ्यद्भावतरङ्गिते रससुधापूरे विमङ्क्षन्ति ये तेषामेव कृते करोमि विवृत्तिं मातस्य सर्वकषाम्। ये शब्दवैदुष्ये प्रीतवन्तः अलङ्कारगुणादिविषये कुतूहलिनः ध्वनिमार्गे विहर्तुम् इच्छुकाः समाधिक मनोहर भावबन्धुरे सुललित रसामृतमये सुन्दर ताडक रूपे काव्ये अस्मि ये मज्जितुम् इच्छन्ति तेषाम् आनन्दाय एव अहं मल्लिनाथः काव्यस्यास्य सर्वाङ्कषा इति नाम्ना व्याख्यानं करोमि इति अस्य श्लोकस्य भावः। 20 सर्गयुक्तमहाकाव्ये 15 श्लोकाः सन्ति। प्रथमसर्गे इन्द्रस्य सन्देशं नीत्वा नारदमहर्षिः कृष्णस्य समीपम् आगतः। शिशुपालस्य दौर्जन्यम् असहनीयं, जनाः दुःखिताः सन्ति। पूर्वं यथा भवान् राक्षससंहारं कृत्वा लोकोपकारं कृतवान् तथा हि इदानीमपि शिशुपालस्य वधं करोतु इति इन्द्रस्य सन्देशं नारदः श्रावितः। कृष्णस्य अभयं नीत्वा नारदः द्वारकानगरात् निवृत्तवान्। तत्समये
तदेव तत्समये एव इन्द्रप्रस्थनगरात् युधिष्ठिरः राजसूययागे उपस्थितं कृष्णम् आहूतवान्। कृष्णस्य मनसि सन्देहः जातः। किं करणीयं, कुत्र गन्तव्यं, विविधे आलोचने स्थितः। ज्ञानपुत्र उद्धवेन बलरामेन सह मन्त्रालोचनं कर्तुं निश्चितवान्। प्रथमं स्वीय अभिप्रायं कृष्णः उक्तवान्। व्याधिः वर्धमानशत्रुः न उपेक्षणीयः इति। कृष्णस्य वचनं श्रुत्वा बलरामः स्वाभिप्रायम् उक्तवान्। इदानीं जैत्रयात्रा उचिता, न तु यज्ञयात्रा। शिशुपालः केवलं लोकपीडितो न प्रवापि अपि शत्रुः। पूर्वं सः रुक्मिणीं तव भार्याम् अपेक्षितवान्। सा न प्राप्ता, अतः कुपितः सः सदा तव अहितमेव चिन्तयति। मनगणाभ्यावृत्या वा कामं शामयति क्षिणि क्रिया समाविहारेण विराभ्यन्तं क्षमेतकः। एवं शिशुपालः बहुवारम् अपराधं कृतवान्। तस्य क्षमा नोचिता इति प्रथमं सः हन्तव्यः। युधिष्ठिरः यागं करोतु अथवा त्यजतु, अस्माकं स्वार्थं वयं साधयामः इति दृढस्वाभिप्रायं प्रकाशितवान्। सभाभवने प्रतिध्वनिः श्रुतः। चित्रदेवता अपि बलरामस्य अभिप्रायम् एव उक्तवत्यः इव। अनन्तरं श्रीकृष्णः बृहस्पतेः शिष्यः उद्धवः प्रति स्वीय अभिप्रायं व्यक्तीकरणे दृक्संज्ञया सङ्केतं दत्तवान्। निःशङ्क्यताः शेषगवीरविधानमदोक्षजः। शिष्याय बृहतां पत्युः प्रस्तावः मदिशदृशः। नीतिशास्त्रस्य अनुकूलवचनं मन्दस्वरेण सह उक्तवान्। प्रथमं कथं विजयार्थिनः तीक्ष्णबुद्धिम् अवलम्बनीयम् इति उक्त्वा बुद्धिया सह उत्साहमपि परमावश्यकम् इति अयं श्लोकेन कथितम्। प्रज्ञोत्साहवतः स्वामी यतेधातुमात्मनि तैः मूलमुदेश्यन्त्या जिगीषोरात्मसम्पदः। अनन्तरं केवलम् उत्साहो न कार्यसाधकः, क्षमा अत्यन्तम् आवश्यकी इति उक्त्वा जागरूकतया व्यवहारं करणीयम् इति एतत् श्लोकेन वदति। उपयामस्थितस्यापि नश्यन्त्यर्थाः प्रमाद्यतः हन्ति नोपश्यमस्तोऽपि शयामृगयामृगान्। स्वरा न कर्तव्या इति उक्त्वा वारं वारम् अपराधं कुर्वन् शत्रुमपि मारयितुम् अनुकूलसमयस्य निरीक्षणं करणीयम् इति एतत् श्लोकेन कथित्वा बलरामस्य अभिप्रायं खण्डितः। कृतापचारोऽपि परैषणां दुष्कृतविक्रिय असाध्यः कुरुते कोपं प्राप्ते काले गतो यथा इति। अल्पस्य विषयकृते बहु प्रयासो रोचितः। मूषकं गृहीतुं पर्वतस्य खननमिव। अपि च शिशुपालस्य समीपे राजसमूहः अस्ति, अतः सः जेतुं न सुलभः। किञ्च भवान् यागाय यदि न गच्छति तदा बन्धुद्रोहो भवति। यागे एव युद्धावकाशो भविष्यति, तत्रैव शिशुपालो हन्तव्यः इति। पूर्वं भवान् शिशुपालस्य अम्बायै एकं प्रतिज्ञावचनं दत्तवान्। शिशुपालस्य 100 अपराधान् मुक्ष्यति इति। यदि ततः पूर्वं तस्य हननं भविष्यति तर्हि प्रतिज्ञाभङ्गो भविष्यति। अतः यागयात्रा उचिता, तदा कार्यद्वयमपि भविष्यति इति वचनम् उक्तवान्। अन्ते सहज चापलदोषसमुद्धत चलितदुर्बलपक्षपरिक्रमः तव दुरासदबीजविभावसौ शलभता लभतामः सुहृद्गणः इति आशीर्वादं दत्तवान्। माम् एतत् अवकाशं दत्तेभ्यः सर्वेभ्यः हरणवर्याय कर्तव्यं क्रियते। शुभाभिनन्दनानि अरुणा महोदये। महान् प्रमोदः। इयं प्रायः 35 वर्षपर्यन्तं वित्तकोशे कार्यं कृत्वा इदानीं संस्कृतं निवृत्त्यनन्तरं संस्कृतम् अधीत्य MA संस्कृतपरीक्षायाम् उत्तीर्य इदानीं PhD कुर्वती अस्ति। महान् प्रमोदः। भवत्या सरलसंस्कृतभाषया सम्यक् अत्र प्रस्तुतीकृतं भवतां पत्रं। धन्यवादाः। शुभाभिनन्दनानि। स्वकीयं शीर्षिकां वदति अनन्तरं मल्काजिगि
मल्काज्गिरि अहल्यावर्य मल्काज्गिरि प्रदेशस्थ सर्वकारीयकलाशालायां शिक्षिका अस्ति, असिस्टेण्ट् प्रोफेसर्। मत्सदासे इत्यदि कृतवती। एतस्याः मार्गदर्शकः PhD मार्गदर्शकः नीलकण्ठः नवाश्रीहरि महोदय। सभाभारत्यै नमः। वेदिकामलकृतेभ्यः सर्वेभ्यः गुरुभ्यः नमः। सभायां विराजमानानां मम आजीवनगुरूणाम् एतत् महत्त्वपूर्णम् अवकाशं दत्तवतां च आचार्यवर्याणां नीलकण्ठमहोदयानां चरणारविन्दयोः शिरसा प्रणमामि। अत्र सभायाम् उपस्थितेभ्यः सर्वेभ्यः अभिवन्दनानि अर्पयामि। अहं डाक्टर् कुरेला अहल्या, गवर्नमेंट डिग्री कॉलेज मल्काज्गिरि। इदानीं मम पत्रस्य अंशः शिशुपालवधस्य मलिनादव्याख्यानदर्पणः इति। अर्थतः शब्दतः च अपि सर्वं भारतवाङ्मयम् ओतप्रेततया व्याप्य संस्कृतब्रह्मा राजते इति श्लोकः संस्कृतमाहात्म्यं प्रकटयति। तादृशसंस्कृतभाषायां पञ्चमहाकाव्यानि प्रसिद्धानि भवन्ति। तानि कालिदासमहाकविना विरचिता कुमारसम्भवं, रघुवंशः, भारवी महाकविना विरचिता किरातार्जुनीयं, माघमहाकविना विरचिता शिशुपालवधं, श्रीहर्षकविना विरचिता नैषधीयचरितं च। शिशुपालवध महाकाव्यं पंचमहाकाव्येषु शिशुपालवधमहाकाव्यम् अन्यतमम्। शिशुपालवधे श्रीकृष्णेन कृतः शिशुपालवधः इति वृत्तो भवति। अत्र 20 सर्गाः सन्ति। अस्य मूलं महाभारतम्। युधिष्ठिरराजसूययागार्थम् आगतः शिशुपालः आह्वानित अतिथीनां पुरतः श्रीकृष्णनिन्दां कृत्वा श्रीकृष्णेन हतः। भारवेः किरातार्जुनीयम् अनुकरणं कृत्वा महाकाव्यम् अरचयत् माघः। नवसर्गगते माघे नवशब्दो न जायते इति आर्योक्तिः अस्ति। किरातार्जुनीय शिशुपालवध नैषधीयेषु निखिल महाकाव्यलक्षणाक्रान्ततया अति प्रसन्न गम्भीरतया अति उपयुक्त व्याकरण प्रयोग प्राचुर्येण च कविमूर्धन्यमागमनीतं शिशुपालवध महाकाव्यं नायकायते। उपमा कालिदासस्य भारवेरर्धगौरवं दण्डिनः पदलालित्यं माघे सन्ति त्रयो गुणाः इति श्लोकः। माघमहाकवेः ख्यातिं प्रकटयति। माघस्य पितुर्नाम दत्तकः, पितामहः सुप्रभदेवश्च आसीत्। माघः क्रीस्तोपरं 7th शताब्दीयः आसीत्। अयं महाकविः घण्टामाघः इति कीर्त्यते। मलिनाथसूरिः। शिशुपालवधस्य 8 व्याख्यानानि सन्ति। तेषु मलिनाथसूरिविरचिता सर्वङ्कषा नाम व्याख्या श्रेष्ठतमा भवति। चारित्रात्मकमेतत्पत्तनस्य समीपे कोलिचलमग्रामे मल्लिनाथः जन्मलेति। कालक्रमेण कोलिचलमं कोलाचलं कोल्चारम् इति रूपान्तराणि प्राप। कोल्चारग्रामः प्रसिद्ध सप्तप्रवाहवनदुर्गामातुः आलयस्य समीपे अस्ति। वनदुर्गामातुः आलयचरितग्रन्थे मल्लिनाथसूरि प्रस्तावना अस्ति। मल्लिनाथः संस्कृत पंचमहाकाव्यानि छात्रेभ्यः अपाठयत्। नैकेभ्यो विद्यार्थिभ्यः साहित्यपाठान् बोधयित्वा अयं महामहोपाध्यायबिरुदमाव। पंचमहाकाव्यानां व्याख्यानानि विरचय्य व्याख्यानचक्रवर्ती इति बिरुदाञ्चितो अभवत्। सकलशास्त्रपारङ्गतत्वात् मल्लिनाथः पदवाक्य पारावार पारिणः इति बिरुदं प्राप। वाराणस्यां बेनारस विश्वविद्यालये मल्लिनाथसूरि नाम्ना पीठमस्ति इति विषयः तस्य माहात्म्यं प्रकटयति। शिशुपालवधस्य मल्लिनाथव्याख्यानदर्पणः। शिशुपालवधे प्रथमसर्गे जगन्नाथदन्तं नारदं श्रीकृष्णः क्रमेण रक्षितवान्। विषयो अयं मल्लिनाथव्याख्यानदर्पणे स्पष्टम् अभवत्। तद् अत्र पश्यामः। विभुः इति पदस्य मल्लिनाथः तत्त्वावधारणसमर्थः स हरिः इति अर्थम् अकथयत्। अनेन अत्र अर्थः स्पष्टं भवति। अत्र काव्यलिङ्ग अलङ्कारः इति व्याख्याकारो विशदयत्। सः श्लोकः एवमस्ति।
भावाकृतिं विभुर्विभक्तावयवं पुमानिति क्रमादं नारदम् इत्यहोहि सः। क्रमात् पूर्वोक्त सामान्य विशेषज्ञानक्रमेण लोकदृष्ट्या इदमुक्तम्। हरिस्तु सर्वं वेदैवेति तत्त्वम्। श्लोके नारदः इति किमर्थं प्रथमा विभक्तिः प्रयुक्ता इति सन्देहः मलिनादेन व्याकरणांशपूर्वकं सम्यक् निवारितः। नारदस्य कर्मत्वेपि निपातशब्देन अभिहितत्वात् न विधीयते। पूर्वोक्त व्याकरणांशस्य वामनं प्रामाणिकतया व्याख्याकारः उट्टङ्कितवान्। अत्र मलिनादः कथं काव्यलिङ्ग अलङ्कारो भवति इति काव्यलिङ्गार अलङ्कारलक्षणम् उट्टङ्कयन् सम्यक् व्यकटयत्। अत्र मलिनादः आवश्यकपदानां विग्रहवाक्यमपि उक्तवान्। बलरामः इदानीम् इन्द्रप्रस्थगमनं मास्तु, शिशुपालवधार्थमेव गच्छामः इति कथयन् शास्त्रोदाहृतं बलमन्यत् अनर्गलं बलमन्यत् इत्यवादि। अन्यदुच्छृङ्खलं सत्त्वमन्यत् शास्त्रनियन्त्रितं सामानाधिकरण्यं हि तेजस्तिमिरयोः कृतः। पूर्वोक्तश्लोकस्य व्याख्यां कुर्वन् मलिनादः एवं जगाद। परव्यसनकाले अनर्गलं सत्त्वम् अन्यत्, मन्वादिशास्त्रोदाहृतं बलमन्यत्। अपि च सः एवम् अवदत्, तयोः सत्त्वयोः विरोधात् एकशास्त्रत्वं न सम्भवति, तेजस्तिमिरयोः सहावस्थानविरोधात् समानाधिकरण्यं न सम्भवति इति मलिनादः व्याख्याने तात्पर्यं स्पष्टतया अवदत्। अन्यदुच्छृङ्खलम् अनर्गलम् इत्यादि रूपेण अवदत्। शिशुपालवधे द्वितीयसर्गे श्रीकृष्णः मम वचनानि सिद्धान्तत्वेन न स्वीकरणीयानि इति विनयेन अवदत्। विद्या ददाति विनयम् इति भर्तृहरिसुभाषितानुसारेण सकलविद्यापारङ्गतत्वात् श्रीकृष्णः विनयं प्राकटयत्। भवद्गिरामवसरप्रदानाय वचांसि नः, पूर्वरङ्गः प्रसङ्गाय नाटकीयस्य वस्तुनः। पूर्वोक्तश्लोकस्य मम वचनानि सिद्धान्त उन्नयनार्थमेव उच्यन्ते, न तु सिद्धान्तत्वेन। नाटके प्रवृत्तस्य प्रवर्तनाय पूर्वरङ्गः इव मम वचनं स्वीकरणीयम् इति व्याख्यां कुर्वन् मलिनादः पूर्वोक्तश्लोकं स्वव्याख्यानकल्पने अदर्शयत्। मलिनादः अत्र पूर्वरङ्गशब्दं समीचीनतया विशदयत्। सो अत्र प्रतिवस्तूपमा अलङ्कारः अस्ति इति अवदत्। अस्मिन् व्याख्याने व्याकरणं, निघण्टुं, दशरूपकं, वसन्तराजीयम्, अलङ्कारं च मलिनादः उट्टङ्कितवान्। अनेन अस्य व्याख्याननैपुण्यं ज्ञायते। भवद्गिराम् इत्यादिरूपेण अवदत्। प्रथमं पूर्वरङ्गस्य ततः प्रस्थानेति च आरम्भे सर्वनाट्यानाम् एतत् सामान्यमिष्यते। माघो घण्टामाघः इति कीर्त्यते। यतो माघः शिशुपालवधे चतुर्थसर्गे पर्वतः सूर्यचन्द्ररूपगन्धाद्वयपरिवेशितगजेन्द्र इव भाति इति अवर्णयत्। सः श्लोकः एवमस्ति, उदयति विततोर्वरश्मिरच्चौ मदामियाति चास्तं वहति गिरिलयं पिलं विखण्डाद्वय परिवारितवारणेन्द्रलीलाम्। अस्य श्लोकस्य व्याख्यानं कविभावनायाः दर्पणायति। सूर्यः उदेति, चन्द्रः याति। तदा सूर्यचन्द्रद्वयोपेतः पर्वतः घण्टद्वयोपेतो गजेन्द्र इव भाति। अत्र व्याख्याने कः उदेति, कः अस्तं याति इति विषयं व्याख्याकारः स्पष्टमकरोत्। उदयति इति पदं सप्तमी विभक्तौ एकवचने अस्ति इति व्याख्याकारः अत्र विशदयत्। हिमदाम्नि अस्तं याति इति अत्र याति इति पदं सप्तमी विभक्तौ अस्ति इति मलिनादः स्पष्टतया अवदत्। अत्र विद्यमान अलङ्कारमपि मलिनादो जगाद। सः अयं श्लोकः कस्मिन् छन्दसि अस्ति इति व्यशदयत्। एवं मलिनादः श्लोकममुं सम्यक् विशदयति। वितता ऊर्ध्वश्च इत्यादिरूपेण कालिन्दीनदी समीपे गच्छन्ति श्रीकृष्णसेनां वर्णयन् कविः श्लोकममुम् एवं व्यरचयत्। उद्धूतमुच्चैः द्वारिणीभिः अंशुभिः प्रतप्तमभ्यन्नतया विवस्वतः आह्लादि कल्हार समीरनामते पुरः पपाकाङ्कुशिया
मलिनाथः श्लोकस्य अस्य व्याख्यां कृत्वा माघस्य भावनायाः तर्पणो अभूत्। तत् यदा हि अभ्यन्नतया इत्यस्य अन्तिकतया इत्यर्थं व्याख्याकारो निगदत्। तदर्थं सः निघण्टुमपि उत्थापितवान्। सः कल्हारम् इति पदस्य सौगन्धिकम् इत्यर्थं निघण्टुप्रमाणपूर्वकम् अवादि। सन्तापमसहमानाः पुरोधायित्वा क्वचिन् शिशिरे जले पतन्ति इति भावः इति मलिनाथव्याख्याने विशदीकृतः। वाजिनीभिः इत्यादिरूपेण सः अवदत्। एवं मलिनाथः शिशुपालवध महाकाव्यस्य व्याख्याने निघण्टून् व्याकरणम् अलङ्कारान् छन्दांसि च इत्यादि कृत्वा सकलशास्त्रपारङ्गत्वं प्राकटयत्। एवं शिशुपालवधस्य मलिनाथव्याख्यानं दत्तम् इति भवन्तः सर्वे अस्मिन् पत्रे विद्यमानदोषान् क्षमन्ताम् इति अहं सर्वान् प्रार्थये। भवताम् आशीर्वादबलेन अहम् अधिकं ज्ञानं प्राप्तुं नाट्यमाला इति विरमामि। अहल्यावर्यायै अहं कर्तव्यं निवेदयामि। अग्रिमं पत्रमस्ति रघुवंशमहाकाव्यस्य प्रथमसर्गस्य मलिनाथसूरेः व्याख्या विशिष्टता। प्रस्तोता वेङ्कटेश्वरमहोदयः प्रायः PPT माध्यमेन प्रस्तौति। पतंजलिभ्यः सिद्धविद्या संप्रदाय प्रवर्तकेभ्यो मुनिभ्यो महद्भ्यो गुरुभ्यः केयूरानि न भूषयन्ति पुरुषं हारान चन्द्रोज्ज्वलाः न स्नानं न विलेपनं न कर्मं न अलङ्कृता मूर्तजाः वाण्येका समलङ्करोति पुरुषं या संस्कृता धार्यते क्षीयन्ते अखिल भूषणानि सकलं वा भूषणं भूषणं संस्कृत अकादम्याः निर्देशकः मम गुरुतुल्यः महाभागः आचार्य विवेकानन्दमहोदयं नमस्कारं कृत्वा अत्र सत्रस्य अध्यक्षः मम सूर्यप्रकाशं सूर्यप्रकाशः अपि नमस्कृत्य इदानीम् अहं तु मन्दः एव संस्कृतविषये। किमर्थमिति चेत् संस्कृतज्ञानं परिमितमेव। कालिदासः उक्तवान्, मलिनाथः उक्तवान् तथा। किन्तु अहं तु अत्र मम आचार्यसहायेन प्रयत्नं करोमि इदानीं। मम विषयमस्ति कालिदासविरचित रघुवंशमहाकाव्यस्य प्रथमसर्गमस्ति खलु। एतत् प्रथमसर्गः यदा अहम् अध्यापकः वृत्तिम् आरम्भं कृतवान् अत्र तदा तत्समये बहूनि वर्षाणि छात्राणां कृते एतदेव बोधनं क्रियते मया। अस्तु इदानीं PPT न आगतवान्। जयन्ति ते सुकृतिनो रससिद्धाः कवीश्वराः नास्ति येषां विषहकाये जरामरणजम्भयम्। पूर्वोक्तश्लोकः कवीनां महात्म्यं प्रकटयति। एतत् सुखमेव। जयन्ति ते सुकृतिनो रससिद्धाः कवीश्वराः नास्ति येषां यशपकाये जरामरणजं भयम्। सर्वासु प्रसिद्धभाषासु कवयः स्वकृतिभिः
మానవ జాతిం అభ్యుదయార్థం సన్మార్గే చాలయంతి. తాదృశ కవయః సంస్కృత సాహిత్యే నైకే సంతి. ఏ కవయః కావ్యం యశసే అర్థకృతే వ్యవహారవిదే శివేతరక్షతయే సద్యః పరనివృతయే కాంతా సంహితతయోపదేశయుగే. एतदपि सर्वं जानन्ति एव. काव्यप्रकाशस्य काव्यप्रयोजन श्लोकमस्ति इति मम्मटोक्तं काव्यप्रयोजन समाजाय ददति. तादृश संस्कृत कविषु अग्रगण्यः कालिदासः इति अर्थो निर्दिष्टश्लोके विनक्ति. पुरा कवीनां गणना प्रसंगे कनिष्ठिकाधिष्ठित कालिदास अद्यापि तत्तुल्य कवेः अभावात् अनामिका सार्थवती बभूव. इदानीं रघुवंशं. कालिदास कृतिषु रघुवंशः प्रसिद्धकाव्यं भवति. काव्यमिदं पञ्चमः काव्येषु अन्यतमं. दिलीपात् प्रभृति अग्निवर्णपर्यन्तं रघुवंश नृपाणां वृत्तान्तं रघुवंश महाकाव्ये वर्णिताः. अत्र 19 सर्गाः सन्ति. अत्र प्रसिद्ध राजानां चरितं विशदतया, अन्येषां राज्ञां चरितं संक्षिप्ततया, अप्रधानानां च चरितं नाममात्रेण च कालिदासो व्यरचयत्. प्रथमसर्गतः नवमसर्गपर्यन्तं दिलीपा रघु अजा दशरथानां चरितम् उपवर्णितं. नवमसर्गतः पञ्चदशसर्गपर्यन्तं श्रीरामचरितम् उपनिबद्धं. ततो अन्तिमसर्गचतुष्टये कुशात् प्रभृति अग्निवर्णपर्यन्तं 24 राजानां चरितं वर्णितमस्ति. वाल्मीक्यादि कविपुंगवानां रचनयाः प्रेरणयाः कविकुलगुरुः कालिदासः रघुवंश महाकाव्यम् अरचयत् इति अधो निर्दिष्ट श्लोको विनक्तिः. अथवा कृतवाग्द्वारे वंशेऽस्मिन् पूर्वसूरिभिः मनौ वज्रसमुत्कीर्णे सूत्रस्येवास्ति मे गतिः. एतत् मया किंचित रावट्लेद भवति नागतं वा पीडीएफ కావాలి. పీడిఎఫ్ లో పీడిఎఫ్ లో ఉంది. పీపీటీ మీరు పీపీటీ అని పీపీటీని పీడిఎఫ్ గా కన్వర్ట్ చేస్తారు. అట్లా అది ఓపెన్ కావట్లేదు. అంటే దాన్ని పీడిఎఫ్ కింద కన్వర్ట్ చేయండి కావాలి. వర్డ్లో ఉంటే కొంచెం చూపిస్తే బాగుంటుంది. केवलं तत्र प्रदर्शयितुं न शक्यते. डीपीडी मास्तु. पीडीएफ तొందరగా వస్తుంది నా దగ్గర. ఇక్కడ ఎందుకు రావట్లేదు? మేడం మీకు పెట్టనా? నాకు పెట్టినా అది కాదు. అంటే ఇది జనరల్ పీపీటీ ఓపెన్ పీడిఎఫ్ చేయండి. एक बार मैडम పంపించండి. సంతోష్ పెట్టి మీకు సరే. అత్ర తీసుకో క్షణం తీసుకో. పర్సెంట్ తత్వం నెక్స్ట్ ఏదది లోగో अथवा कृतवाग्वारे वंशेऽस्मिन् पूर्वसूरिभिः
मनौ वज्रसमुत्कीर्णे सूत्रस्येवास्ति मे गतिः। तत्र कालिदासेन उक्तं यदा एतत् श्लोकस्य अहं प्रथमतया अन्वयक्रमः लिखितमत्र। अत्र अन्वयक्रम अनन्तरं कः विशेषः शब्दानि अस्मिन् श्लोके अस्ति इति मया लिखितमत्र। एतत्तु सर्वं जानन्ति एव, किन्तु अत्र अस्ति मल्लिनाथस्य प्रयोजनं किम् अस्ति इति अस्माकं प्रश्नः एतत् परिशोधनपत्रे अस्ति। तदर्थमेव मल्लिनाथः प्रतिपदानि तत् पदस्य कः विशेषः तत् सम्पूर्णतया उट्टङ्कितः तस्य रचनायाम्। अत्र वंशे एतत् वंशे वंशयोः वंशेषु अकारान्तपुल्लिङ्ग सप्तमी एकवचनमिति एतत् सर्वमपि एतत् जानन्ति एव। तत् दर्शनार्थमेव अहम् अत्र अस्मि इति अस्ति स्तः सन्ति। एतत् अस्ति एकमेव क्रियापदमस्ति अस्मिन् पीपीटी मध्ये। अस्तु, अन्यत् महोदय अग्रे गच्छति। एतदपि अत्र समासः सन्धयः के अस्ति अस्मिन् श्लोके अपि एतदपि मया सूचितमस्ति। अत्र कृतवाग्द्वारे कृतवाक् एव द्वारं यस्य सः एतद् बहुव्रीहि समासः इति। पूर्वसूरिभिः पूर्वे च ते सूरयश्च पूर्वसूरयः विशेषण पूर्वपद कर्मधारयः तैः एतत् अस्मिन् अत्र सन्धयः अपि सूचितम्। अस्तु, अग्रे गच्छतु। अत्र प्रथमसर्गे कः विषयाणि सन्ति इति एकं तत्र दर्शितमस्ति। मङ्गलाचरणश्लोकं, तदनन्तरं कवेः तत्र अहङ्कारखण्डनं, सूर्यवंशगुणवर्णनं, विद्वत् प्रार्थना, एतत् सर्वं जानन्त्येव। एतदपि गच्छतु अग्रे गच्छतु। अत्र मल्लिनाथसूरिः रघुवंश अनेक टीकाः सन्ति, किन्तु रघुवंशस्य अनेक टीकाः सन्ति, परन्तु तासु संस्कृतव्याख्यानासु मल्लिनाथसूरिविरचिता सञ्जीवनी व्याख्या सर्वोत्कृष्टा भूत्वा प्रमाणिकतां भजेत च। मल्लिनाथसूरिः व्याख्यातृषु चक्रवर्ती इति वक्तुं शक्यते। सः पूर्वाचलवंशजात रत्नम् आसीत्। सः महामहोपाध्याय बिरुदानुचितः पदवाक्य प्रमाण पारावर पारीन बिरुदाञ्चितं च आसीत्। सः मल्लिनाथः शतावधानेः पौत्रः, कपर्ति पंडितस्य पुत्रः, कुमारस्वामी सोमपीठ महोदयस्य जनकश्च आसीत्। मल्लिनाथसूरेः कालः क्रिस्तोः परं 14 शतकमिति वक्तुं शक्यते। मल्लिनाथस्य व्याख्याशैली एवं वर्तते। अत्र त्रीणि इहान्वय मुखेनैव सर्वं व्याख्यातये मया। न मूलं लिख्यते किंचित्, न मूलं लिख्यते अत्र न अमूलं लिख्यते किंचित् इति। न नानापेक्षितम् उच्यते। अपेक्षित विषयानि अपि तस्मिन् काव्ये न भवति इति। एतत् त्रीणि विषयाणि मल्लिनाथमुच्चिष्य वक्तुं शक्यते। अत्र रघुवंश प्रथमसर्गस्य मल्लिनाथसूरि विरचित व्याख्यान वैशिष्ट्यता। एतत् मल्लिनाथसूरिः रघुवंश व्याख्या कालिदासस्य हृदयम् आविष्टकार। रघुवंश प्रथमसर्गस्य व्याख्या पश्यामश्चेत् अयं विषयः सत्यमिति ज्ञायते। दृष्टान्तार्थं
रघुवंश प्रथमसर्गस्य काश्चन व्याख्या विशेषान् अत्र पश्याम च इदं रघुवंश महाकाव्यं प्रथमं वागर्ताविव संपृक्तौ वागर्त प्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ इति प्रार्थना श्लोकम् आरभ्यते प्रार्थना श्लोकेन। अत्र प्रायः वागर्ताविव इति पदं वागर्तौ प्लस इव अयवायवसन्धि इति भाव्यते केचन। येषु अयवायवः एषः क्रमात् ऐ औ आय् आवः स्युः इति, किन्तु तत् न उचितम् इति मल्लिनाथस्य व्याख्यया ज्ञायते। अस्य पदस्य मल्लिनाथस्य व्याख्या एवमस्ति, वागर्ताविव इत्यत्र द्वे पदे न स्तः, तत् एकमेव पदं भवति। इवेन सह नित्यसमासो विभक्तिलोपश्च भूत्वा नित्यसम्बद्धो इत्यर्थः सिद्ध्यति वक्तव्यम्। एवम् अन्यत्रापि द्रष्टव्यम्। वागर्ताविव शब्दार्थाविव संपृक्तौ नित्यसम्बद्ध अपि इत्यर्थः। रघुवंश प्रथमश्लोकम् एतत्। अन्यत् अस्मिन् सन्दर्भे अन्यत् श्लोकमस्ति, सोहमाजन्म शुद्धानाम् आफलोदाय कर्माणाम् आसन्मुद्रक्षितीशानाम् आनाकरतवर्त्मनाम् इति पञ्चमश्लोकमस्ति। अस्मिन् सन्दर्भे आजन्म शुद्धानाम् इत्यस्मिन् पदे शुद्धानाम् इत्यस्य निषेकादि सर्व संस्कार संपन्नानाम् इति व्याख्या अस्ति। आजन्म शुद्धानां निषेकादि सर्व संस्कार संपन्नाम् इत्यर्थः अत्र सूचितम्। एतत् प्रायः वयं शुद्धानाम् इत्यस्य शुद्धिः इत्यर्थं स्वीकुर्मः, किन्तु मल्लिनाथेन समीचीना व्याख्या कृता। एतत् संजीवनी व्याख्यामपि अहमत्र दीयन्ते। संजीवनी व्याख्या सोहम् इति, सोहं रघूनाम् अन्वयं वक्ष्ये इत्योत्तरेण सम्बन्धः किं विधानां रघूनाम् इत्यर्थोत्तराणि विशेषणानि योज्यानि आजन्मनः आजन्म रव्येत्यर्थः आन् मर्यादाभि विधेः इति अव्ययीभावः शुद्धानां सुप् सुपेति समासः एवं उत्तरत्र अपि द्रष्टव्यम्। आजन्म शुद्धानां निषेकादि सर्व संस्कार संपन्नानाम् इत्यर्थः। आफलोदाय आफल उदयं फलसिद्धये कर्म येषां ते तत् यथोक्तम् आशेषं प्रारब्धं प्रारब्धान्तरगामिनीम् इत्यर्थः। आसमुद्रं क्षिति ईशानां सार्वभौमौ माना इत्यर्थः। आनाकं आनाकरतवर्त्मनः येषां तेषाम् इंद्र सहचरणम् इत्यर्थः। अत्र पश्यतु, एतत् मल्लिनाथेन बहवः प्रति श्लोकं कृते तस्य बहूनि ग्रन्थानि उदाहरणानि अपि स्वीकृतम्। अहं तु बहवः अत्र अस्ति। नमस्कारः। अमरकोशं बहूनि सन्दर्भानि अमरकोशमपि एतत् स्वीकृतमस्ति। एतद् विषयं रामायणे अपि रामादीनां जातककर्मादीन् दशरथ यथा प्रोक्तमपि तस्य अत्र तेषां जन्मादिक्रियादिनि सर्वकर्माण्यकारणात् एतद् 24 श्लोकमस्ति रामायणस्य 28 सर्गाः। मनुस्मृतौ अपि
षोडशसंस्काराः सम्यक् प्रोक्ताः। एतदपि वैदिकैः मर्मभिः पुण्यैः निषेकादिः द्विजन्मानां कार्यः शरीरसंस्काराः पावनः प्रीत्या चेह च। एतत् मनुस्मृति श्लोकमपि अत्र दीयन्ते। रघुवंशनृपाणां सामान्यलक्षणवर्णनसन्दर्भे कालिदासः रघुवंशराजानः यथाविधि हुताग्न्यः यथा कामार्जितार्थिनः यथापराधदण्डः यथा कालप्रबोधिश्चेति अवर्णयत्। अत्र व्याख्याने व्याख्याकारे मल्लिनाथः एतद् विशेषाणाम् अन्तरार्थम् एव प्रकटीकृतवान्। चतुर्भिः विशेषणैः देवताय जनातिथि सत्कारदण्ड्य दरत्व प्रजापालन समय जागूरक आदीनि विवक्षितानि। एतत् सर्वं बहवः विषयानि अस्ति। अत्र भगवद्गीतायामपि एकं श्लोकं दीयते। अत्र मम पत्राणि तु बहूनि विषयानि अस्ति। अन्तिम एतद् अन्तिम चित्रमस्ति। अत्र तु आधारग्रन्थसूची दीयन्ते। अत्र अहम् एतद् अन्तिमः अस्ति खलु श्रीमहाकवि कालिदासप्रणीतः रघुवंश प्रथमसर्गः। एतद् रविमोहन राव एतत् तेलुगु माध्यमेन मिलितं मया एतत् पुस्तकम्। अत्र संस्कृतप्रचारसमिति मध्ये अस्ति। एतत् पुस्तकमपि सहायेन अहम् एतत् पत्रम् अङ्कितम्। एतत् महत् अवकाशं दत्तवतेभ्यः मम गुरुतुल्यः मम गुरुमपि नमस्कारं कृत्वा मम गुरुः चित्रेखा महाभागाभ्य अत्र इदानीम् अस्ति। एतत् मम महत् भाग्यमस्ति। सर्वेषां शृण्वन्तः भवताम् अपि धन्यवादं वितर्य अहं विरमामि। अस्तु, नमस्कारः। वेङ्कटेश्वर महोदयाय अहं कार्तज्ञं समर्पयामि। अनन्तरं धनञ्जय महोदयः माघमहाकाव्ये द्वितीयसर्गे मणिनाथस्य व्याख्याने प्रदर्शितं राजनीतिशास्त्रमहत्त्वम् अत्र पत्रं प्रस्तौति प्रार्थये। स्वपरिचयं करोतु। नारायणाय नलिनाय तलोचनाय नामाविशेषितमहाबलिवैभवाय नानाचराचरविधायकजन्मदेश नाभिपुराय पुरुषाय नमः परस्मै। सरस्वती नमः। अस्मत् गुरुभ्यो नमः। सभायां विद्यमानेभ्यः सर्वेभ्यः मम प्रणामः। मम नाम धनञ्जयः। अहं सेण्ट् फ्रान्सिस् महिला कलाशालायां कार्यं करोमि अध्यापकरूपेण। मम विषयः अहम् इदानीम् आङ्ग्लभाषायां समर्पणं कर्तुम् इच्छामि। मम विषयः माघमहाकाव्ये द्वितीयसर्गे मल्लिनाथस्य व्याख्याने प्रदर्शितं राजनीतिशास्त्रस्य महत्त्वम्। In this Shishupala Mahakavyam, as we know, it is a great kavyam. It is known as one of the Panchamaha-kavyas. Especially in the second canto, I would like to talk about only the second canto of Shishupala Vadam. I would like to talk about only 3 points mainly here. What I have noticed in the second canto.
one thing, the greatness of Magakavi, in which way he narrated that poem, and the second one is role of Malinatha's commentary, and the third point is greatness of Rajaniti through the words of Balarama and Uddhava with the logical explanation about the quality, Rajaniti. So just I would like to mention one sloka here, sixth sloka of second canto. The poet mentioned in this sloka one word Vipradishedam. The context is, first Narada came and gave the message of Indra according to which Sri Krishna should proceed towards the country, the kingdom of Shishupala. Meanwhile, there came an invitation from Dharmaraja for attending the Rajasuya. Here, one is Surakaryaha, the other one is Suhrit Karyaha. Both are equally important. Such clash is called Vipratisheda. Being a readers, if we want to understand what is Vipratisheda, so we need to go through the commentary. So we have many commentaries on this Mahakavya, Shishupala. So among them, Malinatha's Sarvankusha commentary is the best, no doubt about it. And the sloka says, here it is known the greatness of Malinatha commentary through this meaning, because poet intention was clearly understood by the Sarvankusha commentary only. That is, Vipratishede param karyam, there is a saying. Without help of Malinatha's commentary, Sarvankusha, we cannot understand this point clearly. If we talk about commentaries on Mahakavyam Shishupala, we have many commentaries like Vallabhadeva's Sandeha Vishaushadi commentary is one, which is the earliest one, and Bharatamalli's Shubhoda, Dinakara Mishra's Subhodhini, Gopala's Hasini, etc. But the commentary of the Vyakratru Sarvabhauma Malinatha Sarvankusha is very powerful medium which drives away all the doubts in the minds of the readers. That is why Sarvankusha became very popular, and mostly readers will follow the Sarvankusha. It became very famous also. For example, if you want to prove that, there are few examples I would like to mention here. If you see the 26th sloka of the second canto in the Shishupala Vadam, Shadgunaha Shakyastishraha Siddhyayochadayastrayaha Grandhanaditya Vyakattumiti Durmedasopyalam. The above sloka is the best example to explain the commentary of Malinatha Sarvankusha and the greatness of quality too, means Rajaniti, because the poet used Shadgunaha, Shaktayaha, Siddhaya, like that. So if we want to know the meanings of these words in detail, we need to go through the Malinatha's commentary. Otherwise, directly having seen that sloka, we cannot understand what are the Shadgunas, what are the Shaktayaha, what are the Siddhaya, like that. Because the Shadgunas are 6, Sandhi, Vigraha, Yanam, Asanam, Samshraya, Dvaidi Bhava. If you want to know in detail, so what is Shadgunaha, what is Siddhaya, even Shaktaya also 3, that is Prabhu Shakti, Mantra Shakti, Utsaha Shakti, Siddhayaha, Prabhu Siddhi, Mantra Siddhi, Utsaha Siddhi, like that. From these Siddhis only, Udayaha, more 3 Udayas will be formed. If we want to know in this way, in detail, we should go through the Malinatha's Sarvankusha Vyakhyan. That is the greatness of Malinatha's commentary. Without these commentaries being, which is my personal opinion, it might be, but we cannot understand those poems properly, I felt. And one more example also I would like to mention here, that is 36th sloka of the second canto in Shishupala Vada. Ekasakha Gariyan Shruscha Putrimastauhi Karyataha Yatama Mitro Mitreja Sahaja Prakrutavapi. So here
the Maga, the great poet Maga explains the points, whether political or philosophical, in a subtle manner. It is very difficult to understand his keen observation and his knowledge. But with the single sloka here, so we can see the greatness of the poet and the greatness of commentary of Malinatha. Because there is a scope for the elaborative discussion about the Mitra Mandala and Shetru Mandala. What is Mitra Mandala? What is Shetru Mandala? Generally, if we say Mitras means friends, Shetrus means enemies. Not like that. If you go through the commentary of Sarvankashaha, he mentioned very clearly there are types of friends or enemies are described. They are Sahaja, Prakruta, Krutrima. Like that, three types of friends or enemies are described here. Sahaja Mitraha, relatives. Prakruta Mitraha, neighbors of the neighboring kingdom. And Kritrima Mitraha, one who has become a friend on some agreement or due to some circumstances. In the same way, Shetrus, enemies also three types of Shetrus we can find out. Sahaja Shetruhu means sons of our enemies, and Prakrita Shetruhu, neighboring kings or neighbors, and Kritrima Shetruhu, an artificial enemy by the condition or some behavior. So, like that, see, without commentaries, we cannot understand more, I think. Like this, Balaramaha, especially if you talk about the second canto, main context, Balarama explained his views. So his views in many slokas. As a response to Sri Krishna's words, Balarama expressed his views and advised Krishna to proceed to punish the Chedi king, who is the Shishupala. Like that, Balarama spoke powerful words without yukti. My topic is the importance of Raja Yukti in the second canto, so therefore I have focused there. Without yukti, Balarama suggests many advices he has given. Then, having heard the words of Balarama, Sri Krishna looked at Uddhava and insisted to give his opinion. Then he gave his opinion in a soft manner, which are fit for the polity, means Rajaniti. Then Uddhava, in the way of convincing, the way of talking is very, very important. That is also part of Rajaniti, I felt. Then people will be convinced. So Uddhava, in a gentle and cool manner, went on explaining the things with various pictures to have a clear idea about the future of action. Uddhava's speech is crown of entire Magadhavya because he explained science of polity in Rajaniti with the political manner using different examples. He goes on using a rare word or an exceptional term going against a general rule or a special word which are their occurrence in the literature. As we know, Navashabda Gade Mage Navashabdo Navikhyate. So the poem is understood only. See, everywhere if we see the Magakavyam, we can able to find out new vocabulary, new words, Navashabda, everywhere we have to face. So if we want to understand, so we should go through the commentary of Malinatha's Sarvankashaha, which is the best. And so in that way, we can see the discussion of Balarama and Uddhava here. In their conversation, we can find out the Rajaniti properly. One more sloka I would like to quote here. Tathapi yanmayapite gururityasti gauravam tat prayojaka kartrutvam upaiti mamajalpataha. Here Uddhava started is talking in such a way that Balarama should never feel that his words are contradicted or his views are refuted. Because already Balarama has given few suggestions which are without yukti.
But here, that Uddhava is going to give his opinion without, with yukti and not to make Balarama unhappy. Therefore, he says that the speaking only because Sri Krishna had entrusted the responsibility to Uddhava, regarding him as a senior person whose advice is always valued. In the following sloka, Uddhava explains why he is speaking when the purpose is served by the speech of Balarama. There is no need for Uddhava's speech, but he says that letters, means alphabet, the same words only, may be the same, but the words formed with then it is various ways convey the wider meaning which can convince the people. So this is also part of the Rajayukti I felt here, because same words can give different meaning. People will talk in a same way, but the meaning should be convinced differently. Here we can see the signs of polity, means Rajaniti, in the speech of Uddhava. Actually, I have found many slokas here to speak about Rajaniti, but I would like to mention only one or two. And One shloka, Shadrunya Ume Jita, if it is there, you just yes, it is. That's all, that you because that will use you roughly here and everything. Yeah, Sthane Shamavatam Shaktya Vyayame Vruddhiranginam Ayata Bhalamarambho Nitanam Chaya Sampadaha. Balarama says in the sloka 55, appeasing words do not help, but like that Balarama mentioned, appeasing words should not help to get the success, just the advice to Sri Krishna. But Uddhava explains in the above sloka how the calm nature aids the good result in course of time. So in course of time, the calm nature is also important. It leads to get success for the rulers. The king should go on expedition in the accordance with their capacity. One who starts on without the assessment of his power and physical capacity, though Uddhava conveys the quality full of complexity in a agreeable words. So this is very important to follow the leaders actually. And like that, we have a few more slokas. I would like to mention only important one. Chiragata balatkaro bharinaha chidyayorishu chandhanu vrutti dushadhyaha suhrudo vimanikrutaha. Here Balarama said one thing to the Sri Krishna, enemy should not be ignored. So just you go and fight with Shishupala immediately, like that he advised. So that action should be taken immediately, but Uddhava analyzes the matter in the above words. He means to say that there is no harm if Shishupala is ignored right now. He can be substituted even after some time, but Dharmaraja, who feels offended if they do not go to him, because already Dharmaraja sent invitation to the Sri Krishna to attend the Rajasuya Yajna. So that is first priority, like that advised by the Uddhava. Cannot be convinced even by many agreeable and appeasing words. Here Uddhava suggests Sri Krishna not to give up good people. That is also important thing. This is also part of Rajayukti only. The last point I would like to conclude, this is very, very important one. Sahishye shatamangamsi shunosta idiyatvaya pratiksham tat pratikshayai pitrushvashre pratishrutam. Here we can see the importance of commentary. Pratiksham, pratiksha. Two words are mentioned by the poet here. One is pratiksham means waiting. Then one more thing, pratiksha means pujya, who is respectable, Sri Krishna. So if we want to understand in this way, we need to go through the commentary of Malinatha Sarvantishaha. There is no doubt about it.
This sloka is saying that as we know, Sri Krishna promised to Shishupala's mother that he will forgive the mistakes of Shishupala up to 100. It is very well known story to everyone. The story about is therefore Uddhava advised Sri Krishna to wait for some time to keep up the promise. This should be followed by the leaders, right? This is also part of Raja Yukti only. Thus Sri Krishna heard the speech of Uddhava, which was quite appreciated and distinguished as per the signs of quality, and got up from the seat. So my conclusion is the great poet Magakavi narrated the Rajaniti in Shishupalavatam very well and beautifully. That beauty became most beautiful by the Malinada's Sarvangisha commentary. There is no doubt about it. అవకాశ ప్రదాతృభ్యః మమ గురువర్యాయ నీలకంఠ మహోదయాభ్యः నమస్కారాన్ని సమర్ప్య అహం విరమామి. నమస్కారం. धनञ्जय महोदयाय धन्यवादः. अग्रिमं पत्रं भवानी महोदय समर्पयति. कांट्रिब्यूशन ऑफ श्री मल्लिनाथ इति शीर्षकम्. अनन्तरं भवानी महोदय भद्रका कलाशालायां शिक्षिका, संस्कृतशिक्षिका अस्ति. श्री गुरुभ्यो नमः. ओम सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै. ओम शांति शांति शांति. नमः सर्वेभ्यः. सुप्रभातं सर्वेभ्यः. अहं भवानी त्रिपुरा अस्मि. भद्रका वाणिज्य कलाशालायां महाविद्यालये संस्कृत सह अध्यापिका च. प्रारम्भमाने संस्कृत कार्यक्षमेमं प्राप्तवन्तः. संस्कृत अकादम्याम् अपि च अध्यक्षः श्री नीलकण्ठमहाभागस्य तथा संयोजनदलं धन्यवादानि वक्तुम् इच्छामि. अहं श्री मल्लिनाथ सूरिः तस्य ग्रन्थाः प्रस्तावयिष्यामि. एतत् महान् लेखकः विभिन्नान् प्रतिपादयिष्यामि. यथा न्यायं तथापि इमानि मम ज्ञानस्य श्रेष्ठत्वं दृष्ट्वा सर्वेभ्यः विद्वान् समूहेभ्यः कृपया अनुमोदितवान् इति प्रार्थयते. संस्कृत साहित्यक्षेत्रे आदिमाग्नि अस्मि. क्षमतः तथा अपराधान् क्षम्यताम्. सभासदेभ्यः उपदेशात् आशीर्वादात् च अभिमुख्येन संस्कृतसाहित्ये अधिकम् अभ्यस्तुं प्रारब्धम् इति मम विश्वासः. To be precise, I am very new to this field of Sanskrit literature. I consider myself to be a toddler. I request all the scholarly people to kindly guide me and notify me if there are any mistakes. Kindly forgive me. To begin with, I have a PPT, sir. Sri Mallinatha was a multifaceted personality, known primarily as a commentator and author of Mahakavya. Delving into the unexplored facets of Mallinatha's literary output could potentially yield valuable insights into his creativity and contribute to a deeper understanding of Sanskrit literature. His mastery of various lexicons, that is koshas, Panini's sutras, dharmashastras, works underscores the depth and breadth of this knowledge. Mallinatha's knowledge extended beyond commentary to encompass various darshanas, philosophical systems. His proficiency in grammar, vyakaranam, mimamsa, and nyaya, that is logical system, underscores his versatility as a scholar. The title of Mahamopadhyaya bestowed upon him reflects the recognition of his scholarly achievements. Going to the place of birth of Mallinatha, while his personal lineage isn't extensively documented, some information about his ancestry can be gleaned from Narayana Pandita's commentary on Champu Ramayana, according to which Mallinatha hailed from the Kolachalma family,
Mallinatha's place of residence is traced to a village called as Kolasilama near Patancheru in Medak district of Telangana. The surnames associated with his family as Kolachala, Kolachela, Kolamchala or Kolachella suggest a connection to this village. The mention of Mallinatha's connection with the Kakatiya king Prataparudra through the Kanakabhishekam ceremony indicates his prominence as a commentator by 1410 AD. Mallinatha's citations of Bopadeva, who authored Mugdha Bodha in 12th century AD, and references to Sangeeta Ratnakara, composed during the reign of Yadava king Singhama during 1133 to 1150 AD, provide the lower limits of Mallinatha's period. Mallinatha's quotation from Ekavalli along with his commentary on Tarala on it offers further clues. Ekavalli belonging to Yashobhushanam tribe elegizes King Narasimha of Orissa, who ruled in the first half of 14th century. We come to the contributions of Sri Mallinatha towards Sanskrit literature. Mallinatha's contributions to Sanskrit literature encompass a variety of genres, including commentary, poetry, and Mahakavya. Mallinatha's creative works showcase his versatility as a writer and his deep understanding of various subjects. Some of the creative works of Sri Mallinatha are Raghuvira Charita, Vaishya Vamsha Subhakara, Amara Kosha. While the authorship of certain attributed works like Prabodhini in Telugu and Sanskrit, Uttara Kavya, Bhakti Rahasya remain doubtful due to lack of comprehensive editions. Mallinatha's commentaries continue to be highly regarded and are fortunately available to us in the printed form. We move on to the expertise of Sri Mallinatha. Mallinatha's expertise in Shruti, that is scriptures, while commenting on King Raghu in Raghuvamsham, from chapter 1, 31st shloka, he has cited the Brahmana passage to explain the word Dakshina. Further, to substantiate the view that the sun enters Agni in the evening, Mallinatha has cited a basic Vedic passage. In order to give importance to sun, he has given a quotation. He has explained the Yatha Samkhya concept by referring to the examples of ancillaries often discussed in the works of Mimamsa, quoting sentences from the Brahmanas to point out the importance of relation of order. He has also quoted some lines from the various Upanishads. We move on to the expertise of Sri Mallinatha in grammar, that is Vyakaranam. Mallinatha's mastery of grammar is evident in his extensive scholarship extending beyond a mere acquaintance with a few texts. The sutras of Panini appear to be effortlessly accessible to him as he quotes them profusely throughout his works. These sutras are given dedicated attention in a separate chapter. Notably, Mallinatha delves into the works by Patanjali, the Vrittikara and Kaya, elucidating their complexities. Additionally, Mallinatha's commentary addresses a passage attributed to Vrittikara justifying the meaning of Vishramaya in Raghuvamsham. He points out the lengthening of Sra in Vishramaya, attributing it to the concept of Vyavasthaivi Bhasha. Vyavasthita Vibhasha. Furthermore, he highlights on how certain roots have become transitive with the addition of Upasarga. In other instances, Mallinatha defends the usage of Ubhaya over Ubha in a verse from Raghuvamsham supported by the reference. Mallinatha's citations from the Koshas. Mallinatha's commentary methodology includes citing lines from various dictionaries, that is Koshas, to bolster his interpretations. He meticulously confirms the meanings he assigns to the words by referring to the Koshas. As a commentator, Mallinatha rigorously verifies the meaning of words, considering that Sanskrit offers synonyms for nearly every term. Understanding the poet's specific intentions behind employing particular expressions, epithets, or phrases is paramount for him. His extensive usage of many koshas provides readers with a delightful and awe-inspiring experience. A comprehensive list of the citations from various koshas, including their total numbers where possible, would illustrate his mastery over Sanskrit lexical literature. I have tried to make a list of the koshas or the citations from Amar Kosha
taken from various books like from Shishupala based on the canto and the number of quotations. I have tried to verify. Next we have from the book of Kiratarjaniyam and also from Raghuvamsham and Kumara Sambhavam. We move on to the Darshana literature, the expertise of Mallinatha in the Darshanas. During Mallinatha's era, there was noticeably surge in the speculative systems, with the Vedas being revered as ultimate authority across all the schools of thought. Consequently, interpretations of Vedic texts became indispensable. Despite the presence of earlier commentators, Mallinatha distinguished himself as a capable writer of exegetical commentaries, effectively synthesizing the teachings of various philosophical traditions and literary works. His conscientious study and insightful interpretations reflect his dedication to understanding and elucidating the diverse currents of thoughts prevalent during his time. We come to the Vedic knowledge of Sri Mallinatha. Mallinatha's commentary on Kalidasa's works demonstrate his ability to unveil the Vedic influences embedded with certain verses, thereby highlighting Kalidasa's profound understanding of Vedic traditions. For instance, the notion of there being 12 suns is supported by an Aranyaka text describing the Aruna Ketuka Yana ritual, where it is stated that as a result of this ritual one attains heaven, presided over by principal sun, implying the existence of multiple suns. Mallinatha even provides the names of these suns, showcasing his depth of knowledge in Vedic literature. Furthermore, Kalidasa's mention of Vedic belief that sun deposits his radiance in fire during the night is elucidated by Mallinatha's, underscoring the poet's reverence for Vedic cosmology. Through such insightful commentary, Mallinatha not only illuminates the Vedic substratum of Kalidasa's verses, but also showcases the interplay between classical Sanskrit literature and Vedic thought. We move on to the expertise of Sri Mallinatha in Advaita Vedanta. Mallinatha's profound understanding of Advaita Vedanta is evident in his commentaries, where he adeptly interprets various verses through an Advaitic lens and draws upon Advaitic principles to elucidate complex philosophical concepts. Here are a few examples showcasing his scholarship in Advaita Vedanta. In Kumara Sambhavam, Mallinatha paraphrases Vishnu's elegy using Advaita Vedantic terms and cites lines from the Upanishads that resonate with Advaitic themes. This demonstrates his ability to interpret classical Sanskrit poetry in the light of Advaita philosophy. Mallinatha highlights the Advaitic notion that the absolute Brahman is devoid of any desires, referring a verse in Raghuvamsham and drawing parallels with Advaitic principles found in the Upanishads. In his commentary, Mallinatha interprets the word Maya as Shakti, aligning with Advaita Vedanta's perspective of nature of Maya as the creative power of Brahman. Mallinatha also refers verses in Naishadhiya Charitam that reflect Advaitic doctrines, illustrating his ability to identify and expound upon Advaitic themes embedded with classical Sanskrit literature. He elucidates the concept of fire of knowledge by quoting a verse from Bhagavad Gita, interpreting in the text of a verse in Raghuvamsham, comparing to King Raghu and Aja. In the same way, I have drawn upon few concepts of Mallinatha and the Nyaya system, that is the logical system, where Mallinatha demonstrates two approaches, that is dialectical method and also the syllogistic method. Later we move on to the political science. The knowledge of Mallinatha in political science is also deep-rooted, and from Manusmriti he has described, he has taken quotations. I have sorted out a table for citations of Sri Mallinatha from Manusmriti, where we have, in the next slides, just I would like to show you this. From Manusmriti, sir. I have. You covered almost half point. Nothing left. And lastly, to highlight, Mallinatha was an expert in all the branches of sciences and arts. We can see from his commentaries that he was an expert in Dharma Shastras and also in music and dance. He also gave references of omens, that is, few faiths or beliefs. He also had a scholarship in archery,
Alankara Shastra, epics and Puranas. So I would like to conclude with a small notation. To conclude, Mallinatha emerges as a commentator of unparalleled excellence as evidenced by his extensive commentaries on various literary works. Through meticulous exposition and adept analysis, Mallinatha elucidates the text from multiple perspectives, drawing upon a wide array of sources including grammar, rhetoric, lexions and darshanas. His commentaries not only illuminate the explicit meanings of the text but also uncover their implicit nuances, akin to the sun causing lotuses to bloom or a lamp illuminating the house. Mallinatha's mastery extends beyond literary interpretation. He demonstrates proficiency in multiple fields of knowledge, evident in his original epic on the life of Raghuvira Rama and his tract on the dynasty. His commentary on works such as Ekavalli and Karala showcase his skill in polemics and logical arrangement of ideas. Mallinatha's polymathic approach facilitates a deeper understanding of poetry by integrating insights from various shastras. I thank you all for giving me this opportunity. Thank you. भवत्याः मातृभाषा का अस्ति? एका सूचना ये पत्रवाचकाः पत्रं समर्पयन्तु यदि परिपूर्णतया लिखितमस्ति नो चेत् तद् असम्पूर्णमस्ति तर्हि अनन्तरं विलिख्य पत्रं समर्पयन्तु सप्ताहाभ्यन्तरे अत्र कालपरिमितिः अपि विहिता सप्ताहकाले समर्पयन्तु अनन्तरम् an appreciation of the Raghuvira Charita. An appreciation of the Raghuvira Charitam, poem Raghuvira Charitam. इति अंशम् आश्रित्य रमा महोदया पत्रं प्रस्तौति. नमस्सहाय वागर्थाविव संपृक्तौ वागर्थ प्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ. माता पितृभ्यां जगतो नमो वामार्थजानये सद्यो दक्षिणदृक्पात संकुच व्यामदृष्टये अंतराय तिमिरोपशान्तये शान्तपावनमचिन्त्य वैभवं तं नरं वपुषि कुञ्जरं मुखे मन्महे किमपि तुन्दिलं मनः. For me, one more प्रार्थना श्लोक. तपस्वाध्याय निरतं तपस्वी वाग्विदां वरं नारदं परिपप्रच्छ वाल्मीकिर्मुनिपुङ्गवम्. For me, this is the Prarthana Shloka once again. I submit humbly. Because the moment I got Raghuvira Charitam into my hands, I felt that am I studying Kalidasa or am I studying Valmiki? It's not just for the story, but the way of expression, the way it has been conveyed, the theme it's going to present, and the soul which we call for everything. I feel that once again I am reading Valmiki and also Kalidasa. And for this, I congratulate myself and I congratulate the whole staff of Sanskrit Academy, for it has been giving an opportunity, especially in the month of Phalguna or Magha. Almost every year I have been here in either of these 2 months, either in February or March, to think about the Kokila, Kavya Kokila or Kavi Kokila. Last time I think I have submitted a paper on Champu Ramayana, and I have submitted a paper on Rasakeli of Sri Bhashya Vijay Sarade, which has taken me to heights of, I think, into the skies almost.
I felt like that. And here I extend my heartfelt thanks and congratulations to the Sanskrit Academy for convening a seminar on this great person, Maha Mahopathyaya Malinath Suri Manisha. And for me today, he is a little boy in my lap. Valmiki says in the beginning of his Ramayana, Shrotavya Manasuyaya. And I feel that he should have added even that Patitavya also, Anasuyaya, not only with Anasuyaya, but also with great love and affection. And that's what I have done for the work which I have been assigned. I have been given Raghuvira Charitam, and I wanted to take the commentaries of Malinatha, because everybody knows Malinatha as a commentator more. And for the first time, I heard that there are some kavyas attributed to Malinatha, but I think Professor Madhusudan sir has shared this book with my husband, and it has been given as an opinion to me. I think it's a kind of prize for me for the work which I have published recently, that is Dharma in Action, Valmiki's Vision. I have published my book now. I will share it with you once I am free here. So this is Raghuvira Charita Mahakavyam. It has been attributed to Malinatha. It has 17 cantos and it has nearly 1500 shlokas, 1534 shlokas. And it starts with Rama going into a forest and till he returns to Ayodhya. Means only the exile of Rama, I should say, till Pattabhisheka. And Uttarakanda has been omitted, Balakanda has been omitted, and even Vishwamitra giving his dedication to Rama. They are all told somewhere as background story. As in the cinemas we hear in background, some of the incidents we hear through the sages saying it to Rama, how Rama has been born, like that, how Ahalya has been given salvation, like so some important incidents have been shared by the sages to Rama. And what I personally, yesterday Dr. Subramaniam sir had given a very good paper on this Raghuvira Charitam. Almost all the topics he had covered, and nothing much has been left for me except appreciating it as a kavya. I'm not going to tell about the technical facts, or I'm not going to talk about the meter, I'm not going to talk about the alankaras, I'm not going to talk about his scholarship in various shastras, but as a poet, I would like to introduce some of the shlokas where I felt that they are almost catching the soul of Maharshi Valmiki. That's the reason that I have quoted Tapasvadhyaya Niratam Tapasvi Vagvidam Varam Naradam Paripapracha Valmiki Munipungava. Here the importance is on the word tapaha, and taking that word only, Malinatha has written his kavya on Raghuvira Charita. Though the name reminds us of Raghuvamsha of Kalidasa, here not the excellence or Rama is not just seen as a great soldier or warrior, but a man of heart. We come across where our head and heart should go together, and here Rama has been presented in such a way where he has been giving a helping hand to all the Maharshis. And while examining some of the shlokas, if time permits me, what I wanted to say, I wanted to share with you is, there are so many places where we see that we are reading Kalidasa. Shlokas from Kumara Sambhava, shlokas from Raghuvamsha, and some expressions from Abhignana Shakuntalam. And for Magha and Kiratajarya and Aishwarya Charita, I haven't studied. I should be a humble submission that I haven't gone through those kavyas as I have gone through Kalidasa or Valmiki.
So I restrict myself that the influence of Kalidasa and Valmiki is much on Malinatha. And though he has written extensive commentaries on these three works of Kalidasa, he wanted to continue with the same theme, and also he named it as Raghuvira Charitam. And I think because he has been giving extensive commentary on the Prarthana Shlokas of Kalidasa, he must have missed a Prarthana Shloka, and he could have felt that just like Maga had started his work with the word Shriyaha, here also we find the same word. Shriya Shivam Dhama Sadara Sodaraha Pravishya Ramaha Pitruvakya Gauravat Vanam Mahat Dandagam Ashrayaha Satam Tapasvinam Ashrama Jata Aikshata. Here I see the Ramadrishti. The very first shloka, we are told that Rama had seen the forest. Shriyaha and Shiva, many times, more than 10 times, we come across the word Shiva. Shivaya, Shivopama, also he uses while referring to see Rama and Sita somewhere. And the serene atmosphere, serene observance takes us to some world hereafter. And I felt like that. Shriyaha Dhama Sadara Sodaraha. In one word he said, Sadara Sodaraha, Pravishya Ramaha, Pitruvakya Gaurava. The whole of Balakanda has been conveyed in the very first shloka itself. Vanam Mahat Dandagam Ashrayaha, Satam Tapasvinam. There also he gives stress and emphasis or importance to the word Satam Tapasvinam, where Valmiki had begun with that, even Malinatha has begun. Anulvana Skandha Nishanna Valkala Satishnava Tapa Himabhya Pathasam Lasanti Yatra Pratipanna Gaurava Drumaha Muninam Paricharaka Hiva. Even he felt the trees are nothing else but the Paricharakas. They are like the Munis wearing the Valkala. Very beautiful it is. Yujutva Bhajaha Putavayu Nijjayaha Lata Vitanai Jatilaha Samantataha Samagra Shakha Vihita Dvijashrayaha Mahiruha Yetra Tapodhana Haiva. So the very three shlokas, almost all the 1500 shlokas I feel like reproducing here, if time permits. Vidanvate Yetra Ganabhramechakaha Swakarna Taloktarali Peshalaha Madalasaha Simha Satanana Dashranaihi Kapula Kanduti Sukham Vishaninaha. Again I have taken to Kumara Sambhava. Vidanvate. So, Udiyamanas Tapakastanojvalaha Samiranaspandita Pallavadharaha Manoharaha Yatra Latamahi Ruhan Sadupa Guhanti Madhuprateshanaha. So I don't think that we need to go into more and more cantos to know about Malinatha's pulse as a poet, where he excels. And with this shloka, I come into the main topic. Aranya Virutva Prasavoddvarodgataha Prafulla Pankeruha Padmini Sakhaha Prakalpate Yatra Shivaha Samiranaha Sharira Bhajam Prashamaya Chetasaha. So once again we are told about the shlokas in Kumara Sambhava. Shivaha Samiranaha. So the breezes Rama has enjoyed and the atmosphere Rama has seen. Aikshata, the word, the important word is in the first shloka itself, Aikshata. Rama has seen such a serene forest. And here in this paper, I wanted to say, Bharati Kalidasasya Durvakya Vishamuchita Esha Sanjivini Vyakya Tam Adhyod Jiva Ishati. Yesterday, this word I wanted to tell, but Anantakrishna sir has already taken that pride, Sanjivini. I also thought that just like Hanuman had brought Sanjivini to give life to Lakshmana, Malinatha, though he appears to be so humble in presenting his commentary, he is taking himself to the stature of Hanuman.
because it was like Sanjeevani to the works of Kalidasa. And we are told Prodhyamani Jagannatham Sarvaloka Namaskritam Kausalya Janiyat Ramam Divya Rakshana Samgitam Vishnoratham Mahabhagam Putra Maikshvakunandanam. And in Adhyatma Ramayana, Avirasi Jagannatha Paramatma Sanatanaha Nilotpaladarashyamaha Pitavasas Chaturbhujaha. And all these epithets we are seen in the shlokas of the Munis. They will be telling that Rama has been born to Kausalya and he was like this, like that. So it's once again reading Ramayana before Sri Ramanavami. And I would like to share one beautiful shloka where the sages express their emotion, their joy and their heartfelt thanks when seeing Rama in Dandakaranya. Nishamyatam praptamaranyavasinah priyam vidhatum phalamula panayah vimuktabandha api pakshapatinah prapedire harshayuta maharshayah. Prapedire praptana janma vidya. There is no vidya other than seeing Rama. So where we are told that tam hamsamala sharadiva gangam, like that about prapedire praptana janma vidya. Here also the sages could get such a harsha, maharshila inappatiki kuda api pakshapatinaha prapedire. We are reminded of this shloka. Yasyat yadya shakuntaleti hrudayam samsprushta mutkantaya kantasthambhita bashpavritti kalashas chintadadam darshanam vaiklavyam mama tamadidrishamidam snehad aranyaugasaha pidyanti gruhinah katham nu tanaya vislesha dukkaihi navaihi. And in one more place, Sharabhanga says, Ahaja swagatam testu saphalo naha parishamaha lochane yavanam prapte tvam asadya aswadhya rasayanam. And he says, Maharshavas skandam ananta vikramam pishanga putira kalapa shekaram idam vapuste jagadeka mangalam vayam pivamam atrushiter vilochanayi. So all these shlokas tell that they have enjoyed the very sight of Rama. Though he is seen as an ascetic, he is taken as a Vishnumurti Padam. ఎందుకంటే ప్రపేదరే అనే పదం ఉపయోగించక్కర్లేదు అక్కడ. ఎందుకంటే అసలు విద్య ఆయనే, బ్రహ్మ విద్య, రామబ్రహ్మ. ఆయనను చూసిన తర్వాత ఇంకే పదం ఉపయోగించాలనిపించినట్లేదు. కాబట్టి ఆయన విముక్త బంధ అవి పక్షపాతిన ప్రపేదరే హర్షయుత మహర్షయ. In reminding Kalidasa's Raghuvamsha, we have been told in many shlokas. And then Raghu's Audaryam, we have come across that Kausa has been asked to sleep comfortably for that night to pay his debt to his guru. And Raghu was on the mission of getting him the Guru Dakshina. I'm taking that concept, how he has coined in one shloka. Ananya sadrisha audaryaste ananya sadrisha audaryahte yuyam raghavaha kalu yesha mange shirah krutva lokah swapiti nirbhaya. And the whole of Raghu Audaryam Kausa's story we have been reminded in one shloka. And I'm so happy for that shloka, and I take Malinatha to my bosom. In reminding Magha, in Agastya's words to Rama, idam tu duye bata tapasanam dhutihi pratishtam apahasyati. Here we are reminded of Maghas. Na duye yat satvati sunu makhyam aparathyati kintu dandahyate lokamado dukkha karoti maha. And in once there are some more shlokas where they are like Raghuvamsha. Can I take some time? అసలు నేను ఇవాళ ప్రజెంట్ చేయలేనేమో అనుకున్నాను. I felt a little bit emotional and also I'm not that well. But అనుక్షణం విదన్వానాం గుర్వి జనపదాపదం పంకైక సుహృత్ తీక్ష్ణా యత్ర నోద్యంతి కంటకాః చతుర్వర్ణ స్థితికృతం చతురాశ్రమ రక్షిణాం చతుర్వేద ప్రవీణానాం చతురోదంత సంపదాం
प्रशमे मुनिकल्पानां प्रकोपे रुद्रकर्मणां प्रार्थिप्यः कल्पदारूणां प्रसादे शशिवर्चसाम् स्वायत्ताखिलसिद्धीनां स्वमणिभक्तमन्त्रिणां स्वचापमात्रमित्राणां स्वदार अन्यदक्षिणां बुद्ध्या बृहस्पतिजितां धैर्येणाक्षिपतां धरं कान्त्या कन्दर्पतुल्यानां वीर्येण इंद्रमतीयुषां త్రిలోకీ ఇట్లా ఎన్ని శ్లోకాలు అన్ని మునులు ఈయనకు చెప్పడం అన్నమాట. సో బ్యూటిఫుల్. ఆయన మొదట్లో చదువుదాం ఒకటి. ముని శుభారంభరతం భరతాగ్రజం అగ్రతః నిషణ్ణం అవిషణ్ణాత్మా ప్రోచే ప్రాతేచ సోపమః. Here the Maharshi is also compared to Prachetasa. The Munis who have come in contact with Rama at the very first step of Rama into Dandakaranya, that Muni has been compared to Valmiki. And what that Muni says to Rama, Rishi Shrungasya tapasa kausalyayam tavodayam mahanti chapadanani shushruvanasmi sarvashaha kintu dasharathe tavad vachyami vidushe त्वया कृतावधानेन कर्णयोः क्रियता मदः. ఎంత బతిలాడుకుంటున్నట్లుగా తన చెవులో చెప్తున్నాను, తీసుకోండి. ఉన్నతోయం మహాన్వంశః శ్రీమాన్ ఇక్ష్వాకు సంశ్రయః దృఢ మూలదయా నాసౌ మరుద్భిరివ బాధ్యతే. ప్యూఢోరస్కో వృషస్కందః శ్లోకం గుర్తుస్తున్నాడు. సో సూర్యప్రభో వంశః లాంటివి. సో ద హోల్ కావ్య is so great. And when they enjoy the beauty of nature, they don't stop anywhere because they have something to, they have promises to keep. So Rama has been moving from place to place, and in one shloka he says, though he wanted to stay back there, he did not, because he had something to fulfill. That's why though it is so manohari, he doesn't stay there and moves further. And just like in Ramayana, Maricha comes in the form of a deer, and Rama goes leaving Sita to Lakshmana, and Lakshmana also leaves. And once Maricha is killed and Ravana comes in disguise and takes away Sita, Rama comes back and looks at the Pandashala. Chala beautiful shlokas unnai, oka rendu chaduvutam. Apavidya vrusīghatañjinam kabarodhanta veni chakasitam ఉటజం గత సీతమైక్షత చరిత జ్యోత్స్నమివేందు మండల. మనకే ఇట్లా జారిపోయినట్టుగా అనిపిస్తుంది చదువుతూ ఉంటే. మనకు అదే పదాలు వాల్మీకిలో కూడా చూస్తాం. క్షమ్యతాం, నేను మధ్య మధ్యలో తెలుగులో కూడా చెప్పేస్తున్నాను. సీతా త్వరమాణో జగామాత సీతాదర్శన లాలసః శూన్యం ఆవసతం దృష్ట్వా బభో ఉద్విగ్న మానసః శ్రియా విహీనం విధ్వస్తం సంత్యక్తం వనదేవతైః విప్రకీర్ణార్జున కుశం విప్రవిద్ధ వృసీకటం. అదే ఇక్కడైనా కూడా గుటజం గతసీతం కంటే ముందు అపవిద్ధ వృసీఘటాజినం కబరోద్ధాంత వేణీ చకాసితం గుటజం గతసీతమైక్షత. ఆ గతసీతం అనడంలోనే ఉన్నదంట. సీతలు ఎండిపోయిన పర్ణశాలను చూశాడు, గతసీతం అంటాడు. ఎట్లా అయితే దృష్టా సీత అనకుండా సీతామయ దృష్ట అనే పదం పెట్టి తర్వాత సీత అన్నాడు, ఇక్కడ కూడా గత సీతం అంటున్నాడు. అంటే అక్కడ ముఖ్యంగా పర్ణశాలను చూడటం కాదు, సీత లేని పర్ణశాలను చూడడం అనే దాంట్లో ఒక చిన్న పదం కాయిన్ చేయడంలోనే పైట్ యొక్క గొప్పతనం అంతా తెలిసిపోతాం. అట్లాగే ఆయన రామాయణాన్ని అదే తీసుకొని చెప్పినటువంటి చాలా కానీ కాళిదాస్ పదాలు కొన్ని ఉన్నాయి. అగ్రణి, ప్రపేదిరే, భారతి. ఆయన అంటాడు తమర్థమివ భారత్య సుతయా యోక్తుమర్హసి. ఎట్లా అయితే వాగర్థావివ సంపృక్తంలో గనక మనకు వాగర్థావివ సంపృక్తం వాగర్థ ప్రతిపత్తయేలో జగత పితరవు వందే, ఎట్లా అయితే వాళ్ళిద్దరి యొక్క సంయోగం అనేది చెప్తాడు, అట్లాగే తమ అర్థమేహ భారత్య సుతయా యుక్తుమర్హసి అని కుమార సంభవంలో చెప్తాడు. మామూలుగా మాటలు మాట్లాడాడు అని చెప్పడానికి కూడా ఆయన చాలాసార్లు భారతి అనే పదాన్ని ఉపయోగిస్తారు. ఆయనకు అంత బాగా ఆ భారతి అనే పదము లేక వాగర్థ వివా సంపృక్తో అన్న కాన్సెప్ట్ నచ్చిందేమో మల్లినాథుడికి. మళ్ళీ అదే పదం ఆయన పునరుక్తి దోషం లేకుండా చెప్తూనే వస్తారు.
ఇంకొక మంచి ఉదాహరణ తీసుకున్నాను. శరభంగ మహాముని ఉదంతంలో వస్తుంది మనకి. వాల్మీకి రామాయణంలో శరభంగుడు ఇంద్రుడు వస్తే కూడా వెళ్ళిపోమని చెప్తాడు. అంటే అక్కడే డిక్లైన్ ఆఫ్ ఇంద్ర మనకు తెలిసిపోతుంది అహల్య వృత్తాంతంలో పాటుగా. ఇంద్రుడు వెళ్ళిపోవడం, రాముడు దేవుడు కావడం అనేది అందరికీ మనకు రామాయణం చదివిన వాళ్ళందరికీ తెలుసు. అది అప్పటి నుంచే ఇంద్రుడు అనేది పూజార్హం తను కోల్పోయాడు అనేది డిక్లైన్ ఆఫ్ ఇంద్ర స్టార్ట్స్. వాల్మీకి రామాయణంలో ఏష పంథ నరవ్యాఘ్ర ముహూర్తం పశ్యతాసమా యావత్ జహామి గాత్రాన్ని జీర్ణం త్వచమివోరగః. ఎంత మంచి ఉపమా కాళిదాసస్య అంటాం కానీ ముందు మనం వెళ్ళాల్సింది వాల్మీకి దగ్గరికి. సో అట్లాగే జీర్ణం త్వచమివోరగః అంటాడు ఆయన అరణ్యకాండలో శరభంగుడు. బ్రహ్మలోకం న గచ్చామి త్వాం అదృష్ట్వా ప్రియాతిథిం అంటాడు. ఇక్కడ మనకు రఘువీర చరిత్రలో ఒక శ్లోకం, ఆంతరూపాధి సంక్రాంత మహిమా అపచితామిమా మహిమాపచితామిమా తనుం త్యక్ష్యామ్యహం తావత్ జీర్ణో త్వచమివోరగః. ఎంత ఈజీగా, అంటే కేవలం పదమే కాదు, అక్కడ ఎంత సులభంగా ఒక శరీరాన్ని విడిచిపెట్టడం అనేది జరగగలదో అది ముఖ్యంగా రామబ్రహ్మ దర్శనం అయిన తర్వాత మనకు ఇది తెలిసిపోతుంది అనమాట. పాము కుబుసం విడవడం అనేది ఫిలాసఫీలో అద్వైత ఫిలాసఫీలో బ్రహ్మాండమైనటువంటి ఉపమ. సో ఆ ఉపమ ఇక్కడ మనం వాల్మీకి హృదయానికి దగ్గరగా రఘువీర చరిత్రలో కూడా అంటే 24,000 శ్లోకాలు ఉన్నప్పుడు ఆ కథను 1,500 శ్లోకాల్లో రాయడం అనేది చాలా కష్టం. కానీ ఆయన ఎట్లా చేశాడో, ఏది చూసినా నాకు ఆయన మిస్ అయ్యాడు అనిపించట్లేదు. అంటే అంత సంపూర్ణంగా ఆ ఆత్మను ఆవిష్కరించాడు అని అయితే చెప్పగలం. అట్లాగే మనకు నాహం జానామి కేయూరే నాహం జానామి అని లక్ష్మణుడు చెప్తాడు. కింటు జానామి నూపురం అని చెప్తాడు. నిత్యం పాదాభివందనాత్ అంటాడు. అట్లా రఘువంశంలో కూడా ఒక మంచి శ్లోకం ఉన్నది. మళ్ళీ తిరిగి లంకకు వస్తున్నప్పుడు సీతతో రాముడు పంచుకుంటాడు. ఆల్మోస్ట్ వాల్మీకి ఎంత వాచ్యంగా చెప్పినా కూడా తర్వాత కవులకు మనకులాగానే సీత వియోగాన్ని రాముడి కంటే ఎక్కువ మనం అనుభవిస్తూ వచ్చామేమో. సీత లేనప్పుడు రాముడు అనుభవించిన బాధను ఉత్తర రామచరితకారులు భవభూతి కానీ ఎంతమంది తర్వాత ప్రతిమా నాటకంలో కానీ అట్లాగే ఎన్నో కావ్యాల్లో రఘువంశంలో ముఖ్యంగా 3 సర్గలు ఆల్మోస్ట్ రామచరితం ఉన్నది. అందులో ద్వాదశంలో మొత్తం రాముడు సీతకు చెప్పుకుంటున్నదే ఉంటుంది. అట్లా కొన్ని శ్లోకాలు చదువుతూ ఉంటే ఇందులో ఒక శ్లోకం ఉన్నది. ఆ నూపురాన్ని చూసి ఆయన అనేది చాలా అందమైనటువంటి పోలికలు. సైషా స్థలీ యత్ర విచిన్వత భ్రష్టం మయా నూపురమేకముర్వ్యా అదృశ్యత త్వచ్చరణారవింద విశ్లేష దుఃఖానిలో బద్ధమౌనం. ఆ ఒక్క శ్లోకాన్ని పట్టుకొని ఆ మోగని మువ్వను గురించి దాదాపు 5-6 శ్లోకాలు చెప్పాడు రఘువీర చరిత్రలో. అందులో ఒక్కటే నేను వినిపిస్తాను. అయి నూపుర పాద సంశ్రయం క్యూ సా త్వామపి మామివాత్యజ తవ సౌమ్య సువృత్తతయా సుదృశాం కిన్ను మమేవ నాతృత. అది ఇంకా ఇంకా ఎక్కువ దుఃఖమయంగా ఆ సన్నివేశాన్ని చేశాడు. ఎవరు? మల్లినాథుడు. అంటే రాముడు వాల్మీకి రాముడు కొన్ని చెప్పాడు, కొన్ని చెప్పలేదు. ఇంకా ఎక్కువగా రఘువంశంలో తర్వాత ఉత్తర రామచరితంలో చూస్తాం సీతా పట్ల ఆయన పడినటువంటి విరహ వేదన. ఇట్లా కావ్యాలలో ఇంకా ఎక్కువగా అనిపించింది. అసలు ఆయన సీతను కలుసుకొని మాట్లాడే పదాలన్నింటికీ ఒక లిస్ట్ ప్రిపేర్ చేశాను నేను. ఎంత అందంగా పిలుస్తాడు, ఎందుకంటే పిలవడంలోనే ఉంటుంది కదా ఉన్నదంతా. జానకి అని, మైథిలి అని, రామభద్ర దయిత అని, జనకసుత అని, విదేహపుత్రి అని, శివోపమ అని, నయనానందిని అని, మూర్తాం చారిత్ర దేవతాం అని. ఇట్లా మల్లినాథుడు పిలిచాడంటే రాముడు పిలిచినట్లే, రాముడు పిలిచాడంటే మల్లినాథుడు పిలిచినట్లే అనిపించింది నాకు. సో ఇది ఇంకొక 2-3 శ్లోకాలు రాసేస్తారు. కుమార సంభవంలో మనకు చాలా మంచి శ్లోకం ఉంది. కపోల కండూహు కరిభిర్వినీతం విఘట్టితానాం సరళద్రుమాణం యత్ర శృతక్షీరతయా ప్రసూత సానూని గంధ సురభీకరోతి వనితాచరాణాం వనితా సఖానాం దరీ గృహోత్సంగ నిశస్తభాసః భవంతి యత్రౌషధయో రదన్యాం అతైలపూరాః సురత ప్రదీపా.
निशासु नित्यं निविडांग संग्रहाः महीपतीनामिव यत्र योगिनां फणामणिभ्यः प्रसृतैर्मरीचिभिः प्रदीपकृत्यं प्रदिशन्ति भोगिनः उदीयमानस्तवः स्तनोज्ज्वलाः समीरणाः स्पन्दितपल्लवाधराः मनोहरा यत्र लता महीरुहान् सदूपगूहन्ति मधुप्रतीक्षण फस्ट చదివాను నేను. సో ఇంకొక శ్లోకం అవిస్త్ర విస్త్రంభ దుషస్తపస్వినాం కురంగశావాన్ అవిశంకమాంకగాన్ స మైథిలీ లోచన కాంతి తస్కరాన్ ఉదూఢ శంకాన్ నితరామ శంకత. ఇది దర్భ ప్రయాపహారేషు అనేది, తవాక్ష సాదృశ్యమివ ప్రయుంజతే అనేది, ఇట్లా చదివిన శ్లోకాలు మళ్ళీ ఇక్కడ చదువుతూ ఉంటే రిఫ్లెక్ట్ అవుతూ ఉంటే ఎట్లా ఉందంటే మళ్ళీ మనం ఆ రామాయణం అంతా చదివినట్టుగా వచ్చింది. ఒక్క కిరాతార్జునీయం అన్ని మల్లినాథుడి కూడా చెప్పాను కదా, మాధుడి కూడా చెప్పాను కాబట్టి ఒక్క కిరాతార్జునీయం. విక్షేప ముఖరై యంత్రై ఉత్రాసిత శుకోత్కరా కేదారూపాంతమాసీదుః గాయంత్యః శాలిగోపికాః ఉదయేన ప్రసన్నాని మునే సాగరపాయినః శూరాణాం చ నదీనాం చ మనాంసి చ పయాంసి చ. ఇది మనకు కిరాతార్జునీయంలో శాలిగోపికలు పాడడం గురించి అర్జునుడు వెళ్తూ ఉంటే అక్కడ పల్లెటూరు వాతావరణం అంతా చెప్తూ ఉంటాడు. అట్లాగే ఒక్క ఫిలసాఫికల్ థాట్ ఆఫ్ మణినాథ్ అది సీతను విద్యారూపిణిగా చెప్తూ రేజదు పాలయంతౌ తౌ మైథిలీం రామలక్ష్మణౌ తమః ప్రభేదినీం విద్యాం ప్రబోధ వినయావివ. ఆమె మధ్యలో పెట్టుకొని ఇద్దరు నడుస్తూ ఉంటారు ఇక్కడ ముందు వెనక. ఎట్లా ఉంది అంటే ఏదో సంధ్యాం తర్పయామి సావిత్రిం తర్పయామి గాయత్రిం తర్పయామి అన్నట్లుగా సాయం సంధ్యలు మధ్యే కృత్య సుమధ్యాం తాం జగ్మతుస్తౌ మహౌజసౌ నయనానందినీం సంధ్యాం సూర్యా చంద్రమసావివ. ఉత్ప్రేక్షలు కాదు, ఉపమాలు కాదు, అతిశయోక్తి కాదు, ఎన్నో ఉన్నాయి. అందుకే నేను టెక్నికల్ ఆస్పెక్ట్స్ ఎడలేదు, వాటి జోలికి నాకు అంత ఎక్స్పర్టైజ్ కూడా లేదు. ఐఎమ్ నాట్ దట్ ఎ స్కాలర్. ద ఓన్లీ హ్యాబిట్ ఆర్ ద ఓన్లీ వర్చ్యూ ఐ ఫీల్ ఈజ్ ఎంజాయింగ్ poetry. And with that I conclude with the last shloka. యస్యానుస్మృతిరహం రంభసా ప్రశమని యస్యాస్తి సత్యే స్థితిః యో నిష్కించన తాపసైక శరణం యో మైథిలీ జీవితం యో నిదాంత నిశాచరేశ్వర శిరచ్ఛేద ప్రవీణ త్విషాం పత్యుర్వంశ విభూషణం విజయతే దేవో రఘూనాం పతిః. ఇక్కడ అన్ని ఆల్మోస్ట్ వాల్మీకి హృదయం అంతా ఉన్నది. ఇంకా చాలా శ్లోకాలు ఉన్నాయి కానీ అని నేను చెప్పడం లేదు, సమయం సరిపోదు. సో ఈ అవకాశం ఇచ్చినందుకు మరొకసారి అందరికీ అభినందనలు తెలుపుతూ నా హార్దిక కృతజ్ఞతలు తెలుపుతూ విన్నందుకు మీ అందరికీ కృతజ్ఞతలు తెలుపుతూ ముఖ్యంగా మా గురువు గారు ఇవాళ నా సౌభాగ్యం నా ఎదురుగా నా పేపర్ వినడానికి ముందు కొంచెం జంకాను నేను. ఎందుకంటే నాదంతా కూడా గురుకుల ముఖంలో చదువుకున్నది కాదు, శుద్ధ పాండిత్యం. మా నాన్న కాఫీ తాగుతూనో టిఫిన్ తింటూనో మాకు చెప్పినటువంటి వాక్యాలే మాకు నవసర్గ గతే మాకే నవశబ్దోన విద్యతే దగ్గర నుంచి జస్ట్ శుద్ధ పాండిత్యమే. అయితే ఇందులో ఈయన మాకుడిని మేకుడిని ఇద్దరిని ఒక తాటి మీదకి తీసుకొచ్చాడు కానీ మాకుడి ఛాయలు అయితే పడలేదు అని అయితే అనిపిస్తుంది నాకు. అంత కాఠిన్యం ఈ కావ్యంలో లేదు. బహుశా మనము ఎగ్జాంపుల్ ఒక పాజిటివ్గా నెగిటివ్గా కూడా తీసుకోవచ్చు. కాబట్టి ఈయన మాకుడిని వదిలిపెట్టి మేకుడినే ఎక్కువ పట్టుకున్నాడు. సో తదర్థం నాకు ఈ పుస్తకాన్ని ఇచ్చినందుకు మా వారికి ఇచ్చినందుకు మధుసూదన్ గారికి, ఈ అకాడమీ తరఫున ఈ మంచి సెమినార్ పాల్గొన మాసంలో ఇన్ని కోకిలలు కూర్చుండగా మనల్ని రెండు మాటలు చెప్పేందుకు అవకాశం ఇచ్చినందుకు కృతజ్ఞతలు, నమస్కారాలు. ఆ తర్వాత అది కరెక్ట్గానే బాలకాండమును ఉత్తరకాండాన్ని కన్సిడర్ చేయరు విద్వాంసులు. సో యూఆర్ స్టేకింగ్ ఓన్లీ లైఫ్ తీసుకున్నారు. సభాయే నమః. संस्कृत अकाडेमी पक्षतः मल्लिनाथस्य विषये संशोधनं कर्तव्यमिति यदा अस्माभिः चिन्तितं
प्रायः मासद्वयात् पूर्वं वा मासत्रयात् पूर्वं सर्वथा मधुसूदनेन सह मम संवादः चलति। कदाचित् अहम् उक्तवान् तं यत् मल्लिनाथकाव्येषु रघुवीरचरितम् उदारकाव्यं भक्तिरहस्यम् इति काव्यत्रयं दृश्यते। रघुवीरचरितम् एतावत्पर्यन्तं न प्रकाशितमिव दृश्यते, एवम् उदारकाव्यं च इति यदा अहम् उक्तवान् सः अपि एवं वा इति चिन्तितवान्। तदनन्तरं सः गते मासे विश्वविद्यालयं प्रति गतवान्। तत्र सः एतत् काव्यं दृष्ट्वा तस्मादेव यदा दृष्टवान् तस्मादेव अनुक्षणमेव मां चरवाण्या एकं पुस्तकमस्ति, महाकाव्यमस्ति, भवान् अत्यन्तं चिन्तयति अस्मिन् विषये, अत्र अस्ति, अहम् आनयामि इति। सो तथा रघुवीरचरितं संस्कृत अकाडेमी द्वारा प्रकाशितव्यम् इति मया चिन्तितं, किन्तु एतत् प्रकाशितमस्ति। एवं एकमासात् पूर्वं यदा अस्माभिः चिन्तितं मल्लिनाथमनीषा इति दिवसत्रयसङ्गोष्ठ्याम् आयोजनीया इति, तदा अहम् अस्यै रघुवीरचरितं दत्तवान्। एकमासात् प्रभृति रघुवीरचरितं गृहे चलति। सर्वथा अस्य अयं श्लोकः वर्तते, किन्तु अहं तु सर्वथा प्रियाक्युपैड्। सः तु मां किमपि पृच्छन्ति तिष्ठति, अहम् एवं वा इति अहं वदामि। तथा मम चिन्तनं किं भवति, परस्मिन् दिवसे वरलक्ष्मीं प्रति किं दातव्यं, किं वक्तव्यम्, एवं सूर्यप्रकाशं किं वक्तव्यं, सन्तोषं प्रति किं वक्तव्यं, भरद्वाजः एतत् कृतं वा न वा इति मम मनसि सर्वथा चलति। सः सर्वथा मां प्रतिदिवसम् एकमासात् प्रभृति रघुवीरचिन्तं प्रचलन्ती अस्ति अस्माकं गृहे। एवं ह्यः सुब्रह्मण्यः अपि संस्कृतभाषया एतत् काव्यमुद्दिश्य उक्तवान्। अवाभ्यं चिन्तितं रघुवीरचरितं यदि ह्यः सुब्रह्मण्यः वदति स्म तेलुगु अनुवादम् अहं कर्तुम् इच्छामि इति, तत्पूर्वमेव रमाम् अहं पृष्टवान् आङ्ग्ल अनुवादेन वयं प्रकाशनं कुर्मः इति। रघुवीरचरितं यदि आङ्ग्लभाषया प्रकाशयामः तर्हि लोकं सर्वमपि जानाति इति। सो एवम् आसीत् रघुवीरचित्रस्य उपोद्घातः। धन्यवादाः। इदानीम् अग्रे चालयतु। रमावर्यायै धन्यवादाः। यतोहि सर्वे व्याख्यानानि तु सुपरिचितानि, तानि अधिकृत्य अधिकतया पत्राणि लिखन्ति, सुकरमपि, किन्तु मल्लिनाथस्य रचनाः, स्वतन्त्ररचनाः अधिकृत्य लेखितुं सर्वेपि न पारयन्ति। एवं यदि भागस्वामी संस्कृतज्ञः चलति शक्नुवन्ति। अधुना ज्येष्ठानाम् आशिष अनुमत्या च अयं जनः प्रस्तोतुकामः अस्ति। तदपि महोदयस्य मार्गदर्शनेनैव एतत् सिद्धमस्ति। एतत् कर्तुम् अहं पारयामि। कारणं वैश्यवंशसुधाकरः एवं स्वतन्त्ररचना अस्ति। 1920तमे वर्षे एव एतत् एषा कृतिः लक्षिता अस्मिन् कार्यालये। ग्रन्थालयस्य परिरक्षिता सति अहं तदा लक्षितवती, करोमि इति अपि सङ्कल्पितवती, किन्तु दोषभूयिष्ठमासीत्, पूर्णतया दोषभूयिष्ठम्। अतः पठितवती, अनवगत्य पार्श्वे स्थापितवती। भाग्यवशात् मम ललाटलिखितमस्ति, अतः परिमार्ष्टुं कः शक्नोति इति अस्ति खलु। ललाटलिखितं परिमार्ष्टुं कः शक्नोति इति हितोपदेशे तत्र अस्ति। तर्हि अतः अस्मिन्नेव सप्ताहे प्रमादवशात् वा अथवा सौभाग्यवशात् वा महोदयस्य मुखात् निर्गतं वैश्यवंशसुधाकरः मत्समीपे अस्ति, तत्सम्बन्धः लेखः अपि अस्ति। तर्हि अहं तत् पठित्वा अनन्तरं वी राघवन महोदयस्य प्रस्तावः अपि तस्मिन् लेखे अस्ति। तो तदपि पठित्वा, तदपि सम्पाद्य पठित्वा अनन्तरं द्वितीयवारम् एतदपि पठित्वा विषयम् अवगत्य अहं
किञ्चित् प्रस्तौमि। पश्यन्तु, एते विषयाः वैशंसुजातस्य समीक्षणम्। अत्र मलिनाथरचनाः, मातृकाग्रन्थविवरणम्, एतत् मातृका अस्ति, एषा अमुद्रिता अस्ति। मातृकाग्रन्थविवरणं, कृतिकर्तृत्वविवरणं, कृतिभर्तृत्वविवरणं, कृतिविशेषाः, तस्य कालः, देशः, कृतिहेतुः, सन्दर्भग्रन्थाः, न्यायनिर्णयः, तत्र धर्मासननिर्णयः अस्ति। अनन्तरं संस्कृतवाङ्मये अस्याः कृतेः परामर्शः। एते विषयाः चर्च्यन्ते। अनन्तरम् अत्र मलिनाथविषयस्य कालनिर्णयस्य विषये एव चर्चा अस्ति। सर्वे वदन्ति 1422 1466 इति। अनन्तरं मातृकाग्रन्थे मुखपत्रे 1445 1458 एतन्मध्यकाले कृतिः रचिता इति अस्ति। तत्सर्वमपि अहं दर्शयामि। पूर्वतनम् एकवारं दर्शयामि, अहं सूचयामि परिवर्तनाय। पश्यन्तु, अत्र समुचितं किम् अनुचितं किम् इति अहं लिखितवती। शालिवाहनशके एवम् एतस्मिन् वर्षे 1280 1350 इति मलिनाथकालः निश्चितः। क्रिस्तशके 1358 1428 अस्माकं निर्देशकः नास्ति। यतोहि तस्यैव उपनिदेशकः अस्ति। एकस्मिन् विषये सः जानीयात् इति महोदयेन तत्सर्वं दत्तम्। एतत् सर्वम् अहं सङ्कलितवती। एतत् कुत्र अस्ति? अस्माकम् एतत् विवरणं, कालविवरणं कविजीवितमिति संस्कृत अकादेम्याः एव प्रकाशनम्। अत्रत्य प्रकाशने एव वयं कथम् उपकृताः भवेम एकतद् उदाहरणं। कविजीविते तत्र मल्लादिसूर्यनारायणशास्त्री विरचितं। सः महान् विद्वान्। तो बहु ग्रन्थं परिशील्य सः लिखति। तो तेन लिखितः कालः एषः। तो एवमस्ति। अनन्तरं तत्र वयं परिशीलयामः चेत् ग्रन्थे, मातृकाग्रन्थे श्रीवीरप्रताप प्रौढदेव महारायस्य इति लिखितमस्ति। तर्हि एतौ समकालिकौ, मल्लिनाथः अनन्तरं प्रतापप्रौढदेव महारायः समकालिकौ। अत्र पश्यामः, एवं लिखितमस्ति। अत्र किमस्ति? प्रौढदेवरायः द्वितीयः इति। साधारणतया प्रौढदेवरायः द्वितीयः समकालिकः, मल्लिनाथस्य समकालिकः। अतः तस्य कालम् आश्रित्य मल्लिनाथस्य कालं निश्चिन्वन्ति। तर्हि वैशंसुजातरचनाकालः वि राघवन् महोदयः एतत् सर्वम् उल्लिख्य वदति। तर्हि तदनुसारेण 1445 1450 AD इति। अधुना पश्यामः, किन्तु प्रौढदेवरायः द्वितीयः इति भ्रान्तिः। यतोहि प्रौढदेवरायः प्रथमः अस्ति। तो तस्य शासनकालः एषः शालिवाहनशकः, क्रिस्तशके एतत् अस्ति। तर्हि अनन्तरं 1406 1422 प्रौढदेवरायस्य कालः। अत्र अस्य मल्लादिसूर्यनारायणशास्त्रीमहोदयेन निश्चितः कालः 1358 1428 अस्माकं कविजीवितम्। अनन्तरम् अग्रे पश्यामः, अत्र मलिनाथवंशविवरणम् अस्ति। एकं राघवन् महोदयस्य लेखे अस्ति, अपरं कविजीविते अस्ति अस्माकं ग्रन्थे। पदवाक्यप्रमाणपारावारपारिणः महोपाध्याय विद्वांसितः तेलङ्गानानन्तरम् एकशिलानगरसमीपग्रामवासी कुलाचलवंशप्रदीपः कौशिकगोत्र आपस्तम्भसूत्रः पितामहः अपि मल्लिनाथः। वयं एषः मल्लिनाथः एव प्रतापरुद्रेण वीररुद्रेण कनकाभिषिक्तः। इतः पूर्वं सर्वमपि मल्लिनाथः कनकाभिषिक्तः इति व्याख्यानकर्तारम् उल्लिखन्ति। न, तस्य पितामहः अपि मल्लिनाथः। सो सः मल्लिनाथः प्रथमः शतावधानी, पितामहः शतावधानी। सः शतावधानी मल्लिनाथस्य पितामहः रुद्रदेवेन अभिषिक्तः, वीररुद्रदेवः। तर्हि पितामहः मल्लिनाथः शतावधानी, तस्य पुत्रः तपद्धिपुत्रः मल्लिनाथसूरिः, मल्लिनाथपुत्रौ पेद्दनार्यः अथवा पेद्दिभट्टः, कुमारस्वामी सोमनाथः इति एषः वंशक्रमः। उभयत्र वयं परिशीलयामः चेत् ज्ञायते। अनन्तरं वंशविवरणम् अत्र उल्लिखितमस्ति। कुत्र? प्रतापरुद्रीयव्याख्यानं कुमारस्वामी मल्लिनाथपुत्रः।
कविजीवितम् इति श्री पदवाक्य प्रमाण पारावार पारीण कोलाचल मल्लिनाथ सूरि सुमना विश्वजनीन विद्यस्य विद्वद्गुरोः पेद्दनार्यस्य अनुजयेन कुमारस्वामी सोमपीठिना विरचिते प्रतापरुद्रे व्याख्याने एतदेकमस्ति। अपरमपि वयं वंशगणं कपर्दितनयो कुमारस्वामी लिखति कपर्दितनयो धीमान् मल्लिनाथो अग्रजः स्मृतः द्वितीयस्तनयो धीमान् पेद्दभट्टो महोदयः महोपाध्याय आख्यातः सर्वदेशेषु सर्वतः मातुलेय क्रतौ दिव्ये सर्वज्ञेनाभिदर्शितः एतत्पूर्वं गणाधिपप्रसादेन प्रोचे मन्त्रपरान् बहून् नैषद ज्योतिषादीनां व्याख्याताभूत् जगद्गुरुः पेद्दभट्टसुतः श्रीमान् कुमारस्वामी सम्यकः। इतः पूर्वम् अन्या अपि एका व्याख्या उक्ता खलु पदयोजना चम्पूरामायणस्य पदयोजना एतस्य पुत्रः कृतवान् तत्रापि भिन्न वंशक्रमः दर्शितः इति वयं त्रिधा चतुर्धा वयं प्रदर्शयितुं शक्नुमः निष्कर्षमपि प्राप्तुं शक्नुमः। तदनन्तरम् अत्र मल्लिनाथ कृतीनां विवरणमस्ति एतेषां कृतीनां विषये बहवः उक्तवन्तः। अनन्तरं स्वीयरचनाः अहं स्वीयरचनाम् अधिकृत्य वदामि अतः एते रघुवीरचरितम् इति अस्ति प्रायः रघुवीरचरितं तर्हि उदारकाव्यं भक्तिरहस्यं नक्षत्रपटाध्यायं पादाध्यायम् अनन्तरं वैशवंशसुधाकर मम विषयः वैशवंशसुधाकर पश्यामः मल्लिनाथवैदुष्यं सर्वे उक्तवन्तः। अनन्तरम् अत्र वैशवंशसुधाकरस्य मातृकाग्रन्थः विश्लेषणम् एकः मातृकाग्रन्थः अत्र लभ्यते विवरणं दृश्यते अतः संक्षेपेण तत् प्रदर्शयामि। संख्या अस्ति आर् नम्बर् 9326 कन्नडलिप्यां कन्नडभाषा अस्ति इति विशेषः। एतस्य विषये कोऽपि एतावत्पर्यन्तं विवरणं न उल्लिखितवान्। कन्नडभाषा अस्ति पेजस् पेपर् पेजस् 23 लैन्स् 19 कन्नडभाषा लेटर्स् 7820 कम्प्लीट् इन् 10 चाप्टर्स् इति अस्ति पश्यन्तु। अस्मिन् विषये अपि वयं चर्चामः 10 चाप्टर्स् अस्तु। इदानीं पश्यामः द्वितीयः मातृकाग्रन्थः Manuscript number 1894 Catalog of Sanskrit Manuscripts in the Government Library of Mysore 1922 page 563 वयं यत् PDF ग्रन्थं प्राप्नुमः आर्कैव्स् केवलं 383 पेजेस् पर्यन्तम् अस्ति। एतत् पूर्णग्रन्थः मया न प्राप्तः नो चेत् चित्रमपि अहं प्रदर्शयितुम् अशक्ष्यं। So 2 passages in Telugu language विवरणमस्ति 2 passages only in Telugu language in the middle and at the end. The rest of the text is written in Sanskrit in Telugu script. Anantaram Nelaturi Venkataramanayya, the reader in Indian history at the University of Madras, author Vijayanagara, origin of the city and empire, his other work further sources of Vijayanagara, got the entire text. So katam hastantaram gatam एतत् पश्यामः। So प्रथमम् एषः एतत् लेखितुं ग्रन्थद्वयं लेखितुम् एतत् मातृकाग्रन्थम् आश्रितवान्। So got the entire text rewritten into the Devanagari script. सः प्रथमतया वयं यद् देवनागरी लिप्याम् अधुना प्राप्नुमः अस्माकं समीपे अस्ति एतस्य अनुभवः। अनन्तरं विजयनगर सिटी वास् आल्सो नोन् एस् विद्यानगर एषः एकः विशेषः। तो विजयनगरं विजयनगर साम्राज्यम् इति वदामः वस्तुतः तस्मिन् काले विद्यानगर इति उच्यते यतोहि विद्यारण्यस्वामी तस्य मूलहेतुः अस्ति नगरस्य स्थापने मूलहेतुः अतः विद्यानगरम् इति उच्यते स्म। And all the members of the very first एतदुक्तम्। अनन्तरम् इदानीम् अस्माकं समीपे यः मातृकाग्रन्थः अस्ति तस्य मुखपत्रम् एतत् अत्र बहु विवरणं लभ्यते इति विशेषः। पश्यन्तु मल्लिनाथसूरि कोलाचलं वैशवंशसुधाकरं परिष्कारं 1445-1450 इति भ्रान्तिविषयः। अनन्तरं देवराय 2 किन्तु देवराय 1 इति अहं पूर्वं प्रदर्शितवती। विजयनगर साम्राज्याधिपतिः इति अनन्तरम् अत्र हस्ताक्षराणि कृतानि। कस्य हस्ताक्षरमस्ति पश्यन्तु एतत् अनन्तरं प्रथमम् अत्र आगच्छामः। दिस् मस्ट नाट् बि थ्रोन् अवे। हस्ताक्षरमस्ति 75 दिनाङ्कः 25 सेप्टेम्बर् 1975। अनन्तरं NS कृष्णमूर्ति संख्या 456 अस्माकं अकाडेम्याः अपि एक्सेशन् नम्बर् अस्ति वयं सर्वे कृतम्। अत्र पश्यामः 80 तत्र 75 कृष्णमूर्ति। तो
कृष्णमूर्तिमहाभागः तदा तत् प्राप्तवान् अनन्तरं एतद् 6 to 80 लक्ष्मणशास्त्रिवर्यः कप्पगन्धर्व के.एल्. लक्ष्मणशास्त्री इति भवति कप्पगन्धर्व लक्ष्मणशास्त्रिवर्यः तो एतस्मात् प्रथमतया तत्र आरम्भे कस्यचित् नाम दृष्टवन्तः विवरणे तस्मात् एषः प्राप्नोत् कृष्णमूर्तिमहोदयः कृष्णमूर्तिमहाभागात् लक्ष्मणशास्त्रिमहोदयः 80तमे वर्षे प्राप्नोत् कप्पगन्धर्व लक्ष्मणशास्त्रिमहोदयस्य पुत्री एव कमलामहोदय अतः ततः संस्कृत अकाडेम्याम् एषः मातृग्रन्थः संरक्षितः कप्पगन्धर्व लक्ष्मणशास्त्रिवर्यः 81तमे वर्षे जनवरी मासे 10दिनाङ्के तथा परमपदं प्राप्तः अतः ततः अनन्तरं एतस्य परिशीलनेन वयम् एतत् सर्वम् अनुमातुं शक्नुमः तो इतोपि किमस्ति अत्र सरे कृतिः वैश्यवंश सुधाकरः कृतिकर्ता कोलासनं मलिनाथसूरिः तत् कथम् अत्र मुखपुटे अस्ति अन्तः अपि अन्तः प्रमाणानि भवेयुः तदर्थं परिशीलयामः तर्हि कृतिकर्ता कः विजयनगरसाम्राज्याधिपतिः देवरायः द्वितीयः इति अस्ति अत्र एतस्य आधारे कालः अपि अत्र उल्लिखितं रेर् बुक् यत् सर्वमपि एन्.एस्. कृष्णमूर्ति सेप्टेम्बर् एतद् के.एल्. शास्त्री इतः पूर्वं यदुक्तवती तदेव के.एल्. लक्ष्मणशास्त्री इति अहं यदस्ति के इति तस्य विषये मम निष्कर्षः कप्पगन्धर्व लक्ष्मणशास्त्री अनन्तरम् एतत् हैण्डेड् अन्तिमपृष्ठे यत् लिखितमस्ति पेज् नम्बर् 94 अत्रापि विवरणं हैण्डेड् ओवर् टु डाक्टर् के. लक्ष्मणशास्त्री गारु एट् नेल्लूर् 26 to 80 एतत् अनन्तरम् अन्तिमपृष्ठं प्रथमपृष्ठं दृष्टवन्तः इदानीं कृतेः प्रथमं पृष्ठं पश्यामः मङ्गलश्लोकः इति अथ वैश्यवंश सुधाकरः मङ्गलश्लोकः एषः मङ्गलश्लोकः अस्ति अत्र दोषभूयिष्ठमस्ति इत्युक्तवती खलु पश्यन्तु कञ्चन मङ्गलश्लोकः प्रारीप्सितस्य ग्रन्थस्य निष्पत्त्योः समाप्ते लक्ष्मीनारायणस्याङ्घ्रि कञ्जद्वयजपां भजे अत्र जपां कञ्जद्वयमहं भजे अत्र इतोपि किम् अस्ति विवरणम् इत्युक्ते कृतिभक्तुः विषयं पूर्वं प्रदर्शितवती अत्र लिखति श्रीमद् राजाधिराज परमेश्वर श्री वीरप्रताप प्रौढदेवरायेण विज्ञापितम् तो कृतिभर्ता कः इति अत्र ज्ञायते अपरमेकं तर्हि अस्य हेतुः किं कृतिहेतुः यथा काव्यहेतुः काव्यप्रकाशकः वदति तथा कृतिहेतुः किम् आज्ञापनानन्तरं तत् शासनम् आनीय दृष्टं तद् दृष्ट्वा तेनैव विद्यानगरधर्मासनं कः प्रसङ्गः धर्मासनप्रसङ्गः धर्मासने कश्चन विवादः आगतः तो धर्मासनप्रकारोऽयम् एषा कृतिः धर्मासननिर्णयः अस्ति धर्मनिर्णयः धर्मासनेन विद्यानगरस्य धर्मासनेन कृतः धर्मनिर्णयः यस्तु वैश्यः तर्हि अत्र चर्चितः अंशः कः इत्युक्ते वैश्यः स एव नागरः स एव ऊर्जः स एव तृतीयः सस्य कृषिवाणिज्य स्वाध्याय यजन दानादि कर्माणि अधिकारो अस्ति इत्युक्तम् अस्यां कृतौ वैश्यशब्दः विचारितः तस्य विशेषः कथं विश्लेषितवान् मलिना पश्यामः तदेव अहं प्रदर्शितवती अत्र पश्यामः चेत् एतस्य 88 पेज् प्रथमपृष्ठे एतद् विवरणम् 88 पेज् पश्यामः चेत् निष्कर्षः मल्लिनाथः सर्वं विचार्य वदति किं वदति इत्युक्ते उत्तरापथनगरेश्वर देवतोपासकशब्दानाम् एकार्थः सर्वे अपि पर्यायवाचिशब्दाः अत्र कोमटि भिन्नः वैश्यः भिन्नः ऊर्जः भिन्नः तथा नास्ति अत एव वैश्यवणिगेव वैश्यः वैश्येव वणिगेव वैश्यः वणिगेव नागरः वणिगेव ऊर्जः वणिगेव तृतीयजातेः वणिगेव नगरेश्वरोपासकः स एव उभयकुलप्रसिद्धः स वैश्य इत्यर्थः इति पदवाक्य अत्र कृतिकर्ता वयं कृतिभर्तारम् आरम्भे दृष्टवन्तः अन्ते कृतिकर्तारं पश्यामः इति पदवाक्यप्रमाणपारावारेण कोलाचलमल्लिनाथसूरि विरचित वैश्यवंश सुधारणवे एषोऽपि परिशीलनीयः अंशः वैश्यवंश सुधारणवे वयं किं पश्यामः
वैश्यम ग्रन्थारम्भे वैश्यवंश सुधाकरः ग्रन्थान्ते वैश्यवंश सुधारणः अस्य को वा हेतुः इत्युक्ते तस्य समकालिकः सर्वज्ञसिंहपुत्रः रसायनवसुधाकरं रचितवान् तस्य प्रभावेन एकत्र सुधाकरः अपरत्र सुधारणः इति लिखति अनन्तरं पश्यामः अत्र सर्वत्रापि तदेव उल्लिख्य सूर्यविरचितवैश्यसुधारणं चातुर्वर्ण्य निर्णयो नाम स्मृतिपुराणे चातुर्वर्ण्यनिर्णयो नाम दशमोऽध्यायः इति लिखति तो दशमः अध्यायः वैश्यवंशसुधाकरः दशमः अध्यायः वा अथवा अस्मिन् दश अध्यायाः सन्ति वा इतोधिकाः सन्ति वा इति चर्चनीयांशः तर्हि कः निष्कर्षः प्राप्यते धर्मासननिर्णयेषु वैश्यवंशसुधाकरः दशमे अध्याये उल्लिखितः मलिनाथसूरिणा यः विचारः कृतः सः दशमोऽध्यायः तत्रत्यः अस्य ग्रन्थस्य विषयः एषः एव एतावानेव ततोप्यधिकं नास्ति किन्तु उल्लेखनेन भ्रान्तिः जायते काः भ्रान्तयः अनन्तरं यथा वयं पत्रं लिखामः अनन्तरं बिब्लियोग्रफी लिखामः सन्दर्भग्रन्थसूची तथा तो एषः व्याख्यानानां मार्गदर्शकः अनन्तरं पत्रवाचकानां मार्गदर्शकः अन्ते बिब्लियोग्रफी लिखति कथं लिखति पश्यामः वेदमन्दुनु आधारप्रकरणमन्दुनु साम्नायिप्रकरणमन्दुनु पराशरस्मृति माधवीमन्दुनु अन्ते तेलुगु भाषा अस्ति खलु तस्य अपरमेकम् अस्ति तस्य कण्टिन्यू अस्तु अस्तु पश्यामः तो कृतिभर्तृत्वं श्रीमद्राजाधिराज एतत् सर्वं विचारितम् अभवत् अनन्तरं कृतिहेतुः अस्मिन् विषये अपि अहं विचारं प्रकटितवती प्रौढदेवाय प्रथम द्वितीय पश्यामः कृतिहेतुः किं मङ्गलं विधाय आरम्भे एव हेतुः मङ्गलं विधाय वाणिज्यनैर्जात्य मम निष्कर्षः वाणिज्यनैः विवदमानयोः विवादशान्त्यर्थम् अत्र वैश्य आख्याः जनाः द्वौ वर्गौ स्तः तस्मिन् काले अतः द्वौ वर्गौ अस्माकं ट्रेड् लैसेन्स् पृच्छन्ति वैश्याः वयं ट्रेड् लैसेन्स् पृच्छामः अस्माकम् अधिकारः अस्ति वैश्येतराः कोमटिजनाः अन्य विजातीयाः इति ते वैश्यानां मध्ये अस्ति ते सर्वे अपि नार्हन्ति इति तो विवदमानयोः विवादशान्त्यर्थं तर्हि कः आधारः अधिकारं प्राप्तुं किम् आधारं किं प्रमाणं प्रदर्शयन्ति वैश्याख्याः जनाः इत्युक्ते काञ्चीस्थले एकं शासनमस्ति तस्मिन् शासने के वैश्याः इति उल्लिखितमस्ति अनन्तरं तेषाम् अधिकारस्यापि उल्लेखः अस्ति अतः काञ्चीस्थलशासनोक्तप्रकारेण वैश्यशब्दो अभिधीयते इति मल्लिनाथः प्रथमं तत्प्रमाणं प्रदर्शयति तत्प्रतिपक्षम् अनन्तरं सिद्धान्तः कृतिविषयः वैश्यशब्दविचारविमर्शः वैश्यकर्मविचारविमर्शः अनन्तरं सन्दर्भग्रन्थसूचीम् अहम् इदानीम् इतः पूर्वं दर्शितवती तेलुगुभाषा तद् अनन्तरं धर्मासनस्य धर्मनिर्णयं सूचयति तो अत्र पश्यामः इतः आरभ्य अनन्तरं एतत् सर्वं मार्कण्डेयपुराणमन्दुन्नो भगवद्गीतयन्दुन्नो पद्मपुराणमन्दुन्नो विष्णुधर्मोत्तरं गारुडपुराणमन्दुन्नो विष्णुपुराणमन्दुन्नो विज्ञानेश्वरमूलवचनमन्दुन्नो याज्ञवल्क्यस्मृतियन्दुन्नो नारदीयपुराणमन्दुन्नो वराहपुराणमन्दुन्नो मनुस्मृतियन्दुन्नो भाष्यमन्दुन्नो आपस्तम्भस्तु सूत्रमन्दुन्नो आश्वलायन क्षीरस्वामियन्दुन्नो मम वेदिनियन्दुन्नो वट्टि कट्टीयमन्दु भट्टस्य सुबोधिनियन्दुनु सुप्रबोधमन्दुनु सूरि प्रभेदयमन्दु भूति सूरिभूति वा किमस्ति सुभूति सूरि भेदीयमन्दुनु हरिदीक्षेतयन्दुनु बालप्रबोधिनियन्दुनु लिङ्गभट्टीयमन्दुनु नानाभट्टीयमन्दुनु काचि राजीयमन्दुनु इत्यादि व्याख्यानाలు చూచి మూడు నైగమ వాణిజ్య వణిక్ వైశ్య నాగరాది శబ్దానాం ఇట్టిని అర్థాలు తెలిసి నిశ్చయించి వైశ్యనాగర ఊరజ ఉభయకుల ప్రసిద్ధ ఉత్తమ తృతీయ జాతీయ క్రయ విక్రయ గోపాల కృషి వాణిజ్యాధికారిక స్వాధ్యాయన యజన దానాధికారిక వణిజ వణిక్ హరి నాగర వాణిజ వాణి కోమటి శబ్ద పర్యాయవాచక నిశ్చయः तो मंगलमस्तु श्रीकृष्णार्पणमस्तु इति एवं धर्मनिर्णयं लिखित्वा अनन्तरं सो सन्दर्भग्रन्थ विश्लेषणानि मास्तु पाठित्वा सो कोशाङ्के पुनः तस्य विश्लेषणं इतः पूर्वं
ये ग्रन्थाः उल्लिखिताः तेषां विश्लेषणं क्रमशः कोशः के रामायणं किमस्ति विश्वम्भरसूनोः स्वयंभूपण्डितस्य रामायणव्याख्या पद्मवराहवायुनारसिंह भागवतमार्कण्डे विष्णुपुराणानि इतिहाससमुच्चयः तत्र जाबालिब्राह्मणस्य तुलाधार वैश्यस्य संवादः मनुयाज्ञवल्क्यविज्ञानेश्वरनाथ स्मृतयः पाराशरस्मृति माधवीय व्याख्यानं च धर्ममालचरितम् इति एकं तेलुगुकाव्यं द्विपदकाव्यम् अस्ति तथा कोमटि जनजीवनवृत्तम् एक प्रसङ्गः अस्ति कस्यचित् कथा अस्ति कोमटिजनस्य सा कोशः रत्नमाला अमरकोशव्याख्यानानि बहूनि उल्लिखितानि क्षीरस्वामी नागभट्टः वन्द्यघटीय सर्वानन्दः टीका सर्वस्वकारः सुबोधिचन्द्रीयः हरिदीक्षितीयः प्रबोधिनी मर्मभेदिनी लिङ्गभट्टीय सुप्रबोधक काचिराजीयम् अनन्तरं तो विवादविषयः काञ्चिस्तवशासनं वैश्यः इत्युक्ते नागरः ऊर्जः तृतीयजाते एते त्रयः कर्माणि तेषां धर्मः स्वाध्याय यजन दानादीनि वाणिज्य कृषि पशुपालनादीनि स्ववर्णकन्यया एव विवाहाधिकारः 24 पुरेषु अष्टोत्तरशत दिव्य तिरुपतिषु वैश्यस्यैव वाणिज्याधिकारः नेतरस्य इति प्रतिपक्षस्य वादः अनन्तरम् एतस्य धर्मनिर्णयः वैजातीयः नाम वैश्यस्य शूद्रश्रेयां जातमपत्यमिति एतेषां वादः किन्तु सः वदति वणि कोमटि वाणिव्यापारी वाणिज्यवैश्यः उत्तरादिवैश्यः अन्तिमं वैश्यः नागरः ऊर्जः तृतीयजातिः वणि कोमटि वणिव्यापारी वाणिज्यवैश्यः व्यज्यातिः उत्तरादिवैश्यः पर्यायवाचिशब्दाः एतेषां सर्वेषां वाणिज्याधिकारः अनन्तरम् अत्र साहित्ये कुत्र कुत्र परामर्शः अस्ति महान्तः विद्वांसः एतस्य परामर्शं कृतवन्तः एक डॉक्टर वी राघवन वैश्यवंश सुधाकर of Kurachara Malinath Suri an article published in the journal A History of Indian Literature Dharmashastra and Judicial Literature volume सर्वमपि अस्ति वी राघवन कृतमते अनन्तरं Religion, Law and the State in India 1968 by Duncan अनन्तरं किं लिखितवान् तस्मिन् ग्रन्थे वैश्यवंश सुधाकरमपि कृत्य किं लिखितम् अत्र पश्यन्तु 1422 1466 इति लिखितं प्रौढदेवराय द्वितीयस्य समकालीनः इति लिखितम् एतत् बहु ऐतिहासिकः विषयः इति सः प्रशंसति तो संस्कृतकृतिषु एतादृशः अपि अस्ति इति अनन्तरं Institutions of Learning and the Role of State in Medieval Karnataka Case Study of Vijayanagara 1336 written by Satish Kumar 2007 Kuvempu University किं वदति वैश्यवंश सुधाकरस्य रचयिता जिनदेवन्न कश्चन जैनः किन्तु एतस्य कृतिं मलिनाथे समर्पयन्ति इति एषु अपि एकः चर्चनीयः अंशः अनन्तरं तत्सर्वं उल्लिखितं हिस्ट्री आफ् धर्मशास्त्र पी.वी. काणे महोदयः अपि उल्लिखितवान् स्वग्रन्थे तस्य प्रशंसां करोति सोऽपि 1422 1466 सो वैश्यवंश विवादविषयः कः निर्णयः कः सर्वम् उल्लिख्यते अनन्तरं सर्वत्र देवरायतु केवलं मल्लारि सूर्यनारायणशास्त्री महोदयः अनन्तरम् अस्माकं डाक्री डैरेक्टर् विजयनगरे सेक्स् सर्टनरी कमेमोरेशन वॉल्यूम by कर्माकर एषः प्रसिद्धविद्वान् सोऽपि एतस्य तद्वदति एतस्य विषये वैश्यवंशसुधाकरस्य विषये उल्लिखति अनन्तरं तो एवं वयम् अस्य वैश्यवंशसुधाकरस्य महत्त्वम् अधिकम् अवगन्तुं शक्नुमः तो द्विवारम् अहं प्रयत्नं कृतवती अस्य पुस्तकस्य महत्त्वस्य विश्लेषणं कर्तुम् अध्ययनं कर्तुं प्रकाशनं कर्तुम् इदानीं किञ्चित् अहं आश्वासनं प्राप्तवती कर्तुं शक्यते एतस्य सम्पादनं कर्तुं शक्यते प्रकाशनं कर्तुं शक्यते अन्तिमसप्ताहे कार्यक्रमस्य पूर्वस्मिन् सप्ताहे महोदयेन दत्तेन लेखेन एव अहम् एतादृशं किञ्चित् ज्ञानं प्राप्तुं शक्तवती किञ्चित् तत्र प्रस्तोतुं शक्तवती तदर्थं प्रथमं महोदयाय कृतज्ञतां समर्पयामि तदनन्तरं श्रोतृभ्यः कृतज्ञतां समर्पयामि सम्यक् साधु प्रस्तुतीकृतं वरलक्ष्मी शुभाभिनन्दनानि वैश्यवंशसुधाकरः
सुधार्णवः इति इदानीमपि अस्माभिः दृष्टं। तत्र कश्चन महानुभावः अस्ति यस्य सकाशे प्रायः लक्षशः मैनुस्क्रिप्ट्स् वर्तन्ते। तस्य सकाशम् अहं बहुवारं गतवान्। वैश्यवंशसुधाकरः सम्पूर्ण तारपत्रग्रन्थः तस्य सकाशे वर्तते। यथा తెలుగులో మాట్లాడతాను, చిన్నప్పుడు మా పిల్లవాడు అన్నం తినకపోతే అమ్మ అది ఇస్తాను ఇది ఇస్తాను చూపెడుతూ మొత్తం అన్నం తిప్పేస్తుంది, ఏమి ఇవ్వదు కదా. తథా అయం మహానుభావः अपि सर्वं दर्शयति अनन्तरं पश्यामः इति प्रेषयति तथा नैव ददाति सो अहं प्रार्थितवान् यदि भवन्तः आङ्ग्लभाषया अनूद्य दास्यन्ति चेत् सः समर्थः कर्तुं शक्नोति, आङ्ग्लभाषया कर्तुं शक्नोति, तेलुगुभाषया कर्तुं शक्नोति, महान् विद्वान् अस्ति, अधिवक्ता अस्ति, महानुभावः। तम् अहम् अस्माकं सन्तोषः एवं सूर्यप्रकाशः बहुवारं गतवन्तः तस्य सकाशं। अहं स्वयं बहुवारं प्रार्थितवान् चरवाण्या अपि, भवन्तः यदि आङ्ग्लभाषया लिखित्वा दास्यन्ति चेत् संस्कृत अकादम्याः प्रकाशनं कुर्मः इति। न जाने भगवतः कृपा कथं वर्तते, कदाचित् वयं प्राप्नुमः। एवं च आङ्ग्लभाषया सहितं वैश्यवंशसुधाकरम् अचिरकालादेव वयं प्रकाशनं कुर्मः इति चिन्तयामि। भवत्सु अनेके तं महानुभावं जानीयुः, जितेन्द्रबाबु महोदयः तस्य सकाशे वर्तन्ते। इदानीम् अग्रे चालयतु। वरलक्ष्मी अभिनन्दनीया, इदानीम् अग्रे चालयतु। Yes. Yes. इदानीं पत्राणि भोजनोत्तरम् अवशिष्टानि। नमस्ते भाई। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरु साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। पूज्येभ्यः अस्मद्गुरुभ्यः नीलकण्ठ महोदयेभ्यः तथा शशिरेखा महोदयाभ्यः अन्येभ्यः सर्वेभ्यः अग्रजेभ्यः पुनः एतस्मिन् सारस्वतकार्यक्रमे समवेतेभ्यः नमांसि भूयामसि। सत्राध्यक्ष वचांसि कानिचन वक्तव्यानि कृत्वा वदामि। सर्वप्रथमम् अहं कश्चन नूतनः विचारः अत्र मया दृष्टः अद्य। कश्चन भावुकः दृष्टः, अन्यः अनुसन्धाता दृष्टः मया। एवं तत्र कथं संस्कृतजगति संस्कृतगवेषकाः संस्कृत अध्येतारः कार्यं कुर्वन्ति इति अपि द्रष्टुं मम अवसरः लब्धः। एतस्मै अवसरकल्पकाय अहं धन्यवादं व्याकृत्य प्रकृतसत्रे किं जातमिति स्थालीकुलाकन्यायेन किञ्चित् वच्मि। सत्रेऽस्मिन् 7 पत्राणां वाचनम् अभवत्। तत्र पत्रचतुष्टयं संस्कृतभाषया, पत्रत्रयम् आङ्ग्लभाषया च आसीत्। यदि इतोपि वक्तव्यं चेत् पत्रद्वयं मल्टी लैंग्वेज बहुभाषा माध्यमेन। तत्र एकं पत्रं भवति रमा महोदयायाः, अपरं भवति वरलक्ष्मी महोदयायाः। एवम् आहत्य संस्कृतभाषया 4 पत्राणि, आङ्ग्लभाषया च 3 पत्राणि अत्र पठितानि। यदि विषयदृष्ट्या पश्यामः चेत् शिशुपालवधस्य व्याख्यानम् आधारीकृत्य पत्रत्रयम् आविष्कृतं। पुनः मल्लिनाथस्य वैयक्तिकरचनायाः आधारेण यथा कंट्रिब्यूशन ऑफ मल्लिनाथसूरि, पुनः रघुवीरचरितं
इदानीं वैश्यवंश सुधार्णवः अथवा सुधाकरः एवं वैयक्तिकरचनानाम् आधारेण अपरं पत्रत्रयमासीत् आहत्य 7 पत्राणि इत्युक्तवान् तत्र सर्वप्रथमम् अरुणागण्टि महोदयायाः आसीत् ताः वस्तुतः अभिनन्दनयोग्याः यतोहि वित्तकोशे कार्यं समाप्य रिटैर्ड् भूत्वा इदानीं संस्कृते रुचिं प्रदर्शयन्ति इति महान् सन्तोषकरः अंशः वयं धन्यवादसहितं प्रणामानपि समर्पयामः यतोहि एतस्मिन् काले संस्कृत अध्येतॄणाम् आवश्यकता अथवा संख्यायाः आधिक्यम् अस्माकम् अपेक्षितं वर्तते तासां तत्र विचारः वर्तते संस्कृतं मया अध्येतव्यं तदर्थं वयं प्रणामान् ज्ञापयामः तत्र भवत्याः सर्वङ्कषः व्याख्यानस्य विषयः आसीत् पुनश्च राजनीतिविषये तत्र भवत्या सम्यगेव निरूपितमासीत् पुनः द्वितीया आसीत् डाक्टर् अहल्या महोदय असिस्टेंट प्रोफेसर सन्ति पुनः अस्माकमेव विश्वविद्यालयात् एषः अपि महोदयाः सन्ति शिशुपालवधस्य मल्लिनाथव्याख्यानस्य दर्पणः इति विषयः स्वीकृतः सम्यक् तत्र एताभिः महोदयाभिः प्रतिपादितमस्ति अहल्या महोदयया पुनः तृतीयं पत्रमासीत् अस्माकम् अग्रजैः वेङ्कटेश्वर्लु महोदयैः प्रतिपादितमासीत् रघुवंश प्रथमसर्ग मल्लिनाथसूरेः व्याख्या वैशिष्ट्यम् इति विषयम् आधारीकृत्य एते महोदयाः पीपीटी माध्यमेन प्रदर्शनं कृत्वा पत्रं प्रस्तुतवन्तः महान् विषयः तैः प्रतिपादितः एकस्मिन् श्लोकसन्दर्भे सर्वेषां पदानां तत्र 3 वचनानि प्रदर्शितानि कथं तत्र कश्चन श्लोकः अथवा कृतवाद्वारे इति श्लोकं स्वीकृत्य तत्र यानि पदानि सन्ति तेषां सर्वेषामपि पदानां सुमहती व्याख्या तत्र प्रदर्शिता अस्ति पुनः चतुर्थमस्ति डाक्टर् धनञ्जय महोदयः सेंट फ्रांसिस महिला महाविद्यालये कार्यं कुर्वन्ति एतैः महोदयैः तत्र आङ्ग्लभाषया सम्यक् प्रतिपादितः विषयः स्पष्टम् एकम् अहं चिन्तयामि विषयं सर्वत्र यदि वयं पश्यामः गच्छामः एतादृशसभासु समयः अभूत् इति किमपि कुर्वन्ति तत्र बेल् इत्यादि स्थापयन्ति तेन मनस्थं विषयं वक्तुम् अवसरं यदि प्राप्नुमः चेदपि कदा सा घण्टानादः सः आगच्छति इति मत्वा विषयस्य उपस्थापनं सम्यक्तया कर्तुं न प्रभवामः तदापि अत्र तादृश अवसरः न दत्तः सर्वेपि यथा अस्माकं मल्लिनाथमहोदयः सर्वतन्त्रस्वतन्त्रः वयमपि अत्र तादृशम् अवसरं प्राप्तवन्तः एषः महान् विचारः संस्कृतपरिषदः इति कृत्वा धनञ्जय महोदयः यद्यपि समयः अभवत् तथापि सम्यक् समीचीन शैल्या सुलभ आङ्ग्लभाषया च सम्यक् प्रतिपादितवान् बहु विषयाः सन्ति तत्र षड्गुणाः शक्तयस्तिस्रः पुनः एकम् अत्यन्तं आसीत् रुचिकरं मित्रमण्डलं शत्रुमण्डलं तत्र सहज प्रकृतकृत्रिमभेदेन इति त्रिधा तस्य भेदाः सर्वेपि एवमेव प्रदर्शितवन्तः पुनः पञ्चमं पत्रमासीत् भवानी त्रिपुरा महोदयायाः एतत् पत्रं तु सर्वं नामूलं लिख्यते किञ्चित् कीनोट् अड्रेस् इति वस्तुतः इतः परं मया किमपि कर्तव्यं नास्ति इति वक्तुम् अहं शक्नोमि भवानी त्रिपुरा महोदयाः बहु किमपि तत्र प्रदर्शितमासीत् यथा ग्रेट्नेस् आफ् मल्लिनाथ प्लेस् आफ् बर्त् कन्ट्रिब्यूशन् टु संस्कृत expertise in darshan expertise in vedic knowledge so many things are produced and described here and next honorable madam Rama Mahodaya कथं कश्चन भावुकः काव्य रसास्वादं सहृदय हृदयाह्लादे काव्यम् इत्युच्यते तर्हि महोदयाभिः एतस्य काव्यस्य नितराम् आस्वादनं
कृतमासीत् अहं तत्र आसमिति कृत्वा तासां मुखवैवर्ण्यं द्रष्टुं न अशकवम् तत्र भवामि चेत् कथं तासां महोदयानां भावनाः मुखात् निःसृताः सन्ति इति अहं ज्ञातुमपि शक्नोमि द्रष्टुमपि शक्नोमि परन्तु बहु विषयाः